अथो श्रीमद्भागवजी महापुराणे परमहंस संहितायां वैयाशिक्षा एकादशस्कंधे एकोविंशोऽध्यायः प्रारंभः श्री भगवान उवाच या एतानो मत्पथो हित्वा भक्ति ज्ञानो क्रियात्मकं क्षुद्राणो कामांश्चलै प्राणैर्यजुषन्तः संसरन्ति ते शेषे अधिकारे जनिष्ठा सगुणः परिकीर्तितः विपर्ययस्तु दोषः सद् उभयोरेषो निश्चयः शुद्धि अशुद्धि विधीयेते समानेषु अपि वस्तुषु द्रव्यस्य विचिकित्स्वार्थं गुणो दोषौ शुभाशुभौ धर्मार्थं व्यवहार धर्मार्थं व्यवहारार्थं जात्रार्थं इति चानघो दर्शितो अयम् मयाचारो धर्मम् उद्वहतां धुरं भूम्यप्यो अग्नि नीलाकाश भूतानां पञ्चधातवः आब्रह्म स्थावरादीनां शरीरा आत्मो संयुतः वेदेन नाम रूपाणि विषयानि समेष्वपि धातुषु उद्भवो कल्पन्तो एतेषां सार्थो सिद्धये देशकालादि भावानां वस्तूनां ममो सत्तमो गुणो दोषो विधीयेते नियमार्थं हि कर्मणां अकृष्ण सारो देशानं अब्राह्मणो असुचिर भवेद् कृष्ण सारो अपि असौ वीर कीकटा संस्कृतेरीणम् अकृष्ण सारो देशानं अब्राह्मण्यो असुचिर भवेद् कृष्ण सारोऽपि असौ वीर किकटा संस्कृतेरीणम् कर्मण्यो गुणवान् कालो द्रव्यतः सतः एव वा यतो निवर्तते कर्म स दोषो अकर्मः श्रितः कर्मण्यो गुणवान् कालो द्रव्यतः सत एव वा यतो निवर्तते कर्म स दोषो अकर्मः श्रुतः द्रव्यस्य शुद्धि अशुद्धि च द्रव्येन वचनेन च संस्कारेणाथो कालेन महत्त्वाल्पोतयाथो वा शक्त्या शक्ताथो वा बुद्ध्या शक्त्या शक्ताथो वा बुद्ध्या समृद्धा च जगात्मनि अघं कुर्वन्ति यथा देशावस्थानुसारतः धान्यो दार्वो स्थितन्तूनां रसोतयसचर्मा चर्मणां कालो वायु अग्निं मृत्वै मृत्योयै पार्थिवानां जुतायुतै धान्यो दार्वो स्थितन्तूनां रसोस्तयसचर्मणां कालो वायुअग्नि मृत्युत्वै पार्थिवानां जुतायुतै अमेद्धो लिप्तं यदजेनो गन्धलेपं व्यपोहति अमेद्धो लिप्तं यदजेनो गन्धलेपं व्यपोहति भजते प्रकृतिं स्तस्यो तत्सौचं स्तावदिश्वते स्नानदानतपो अवस्था वीर्यसंस्कारकर्मभिः
मत्श्रित्वा चात्मनः शौचं शुद्धः कर्माचरेद्यः स्नानदान तपो अवस्था वीर्य संस्कार कर्म भी मत्श्रित्वा आत्मनः शौचं शुद्धः कर्माचरेद्यः मंत्रशोच परिज्ञातम् कर्म शुद्धिर्मदर्पणम् धर्मः संपद्यते सर्वैर् अधर्मस्तु विपर्ययः क्वचिद्गुणयोऽपि दोषः साददोषयोऽपि विधिनगुणः गुणदोषार्थो नियमस्तत् तद्भेदामेव बाधते क्वचिद् गुणयोऽपि दोषः साद् दोषयोऽपि विधिना गुणः गुणदोषार्थ नियमस्तद्भिदामेव बाधते समान कर्माचरणं पतितानां न पातकम् औत्पत्तिक गुणः संगो न शयानः पतति अधः यतो निवर्तेत विमुच्येत ततस्ततो एषो धर्मो नृणां क्षेमः शोको मोहो भयापः विषयेषु गुणाध्यासात् पुंसः संगोस्ततो भवेत् संज्ञातत्रो भवेत् कामः कामादेव कलिर्नृणां कलेर्दुर्विषः क्रोधः ततः स्तम अनुवर्तते तमसा ग्रस्यते पुंसः चेतना व्यापिनी द्रुतं तया विरहितः साधो यन्तुः सुन्नाय कल्पते ततो अस्सो स्वार्थो विभ्रंसो मूर्छितस्यो मृतस्य च विषयाभिनिवेशेन नात्मनं वेदो न परं वृक्षो जीविकया जीवन् व्यर्थं भस्तेव यः ससन फलो श्रुतिर्यं नृणां न श्रेयो रोचनं परं श्रेयो विवक्षया प्रोक्तं यथा भैषज्जरोचनम् उत्पत्त्वैव हि कामेषु प्राणेषु सज्जनेषु च उत्पत्त्वैव हि कामेषु प्राणेषु स्वजनेषु च आसक्तो मनसो मत्ता आत्मनो अनर्थो हेतुषु न तानो विदुषः स्वार्थं ब्रह्मतो हो वृजिनाद्धनि कथं जुञ्ज्यात् पुनःस्तेषु तान् स्तमो विशतो बुधः एवं व्यवसितं केचिद् अविज्ञायो कुबुद्धयोः फलश्रुतिं कुसुमितां न वेदज्ञा वदन्तिः कामिनः कृपणा लुब्धः पुष्पेषु फलबुद्धयोः अग्निमुग्धा धूमतान्ता स्वं लोकं न विदन्ति ते न ते मामङ्गो जानन्ति हृदिस्थं य इदं यतो उकत्थ शस्त्राहि अशुत्रिपो यथा निहारचक्षुषः ते मे मतम् अभिज्ञायो परोक्षं विषयात्मकः हिंसायां यदि रागः स्वात् यज्ञः एव न चोदना ते मे मतम् अभिज्ञायो परोक्षं विषयात्मकः हिंसायां यदि रागः
शाद यज्ञ एवो न चोदना हिंसा विहारा ही अलब्धई पशुभिः स्व सुखेच्छया जजन्ते देवता यज्ञै पितृभूतो पतिनो खलः स्वप्नो उपमं ममं स्वप्नोपमं ममं लोकं मसंतं श्रवणो प्रियं आशीषो हृदि संकल्पो त्यजन्ति अर्थानो यथा वणिक रजः सत्तो तमो निष्ठा रजः सत्तो तमो जुषः उपासतो इन्द्र मुख्यानो देवादीनो न यथैव माम् इष्टेह देवता यज्ञैर् गत्वा रंसा महे दिवि इष्टेह देवता यज्ञैर् गत्वा रंसा महे दिवि तशान्तो इहो भूयास्मो महाशाला महाकुलः एवं पुष्पितया वाचा व्याक्षिप्तो मनसां नृणां मानिनाञ्चाति लुब्धानां मद्वार्ताम् ओपि न रोचते वेदा ब्रह्मात्मविषयास्त्रिकाण्डविषया इमे परक्षो बाधा ऋषयो परक्षं ममो च प्रियं शब्दो ब्रह्म सुदूर्बोध्यं शब्दो ब्रह्म सुदूर्बोधं शब्दो ब्रह्म सुदूर्बोधं प्राणेन्द्रियो मनोमयम् अनन्तपारं गंभीरं दुर्विगाह्यं समुद्रवत् मयूपोबृंहित्वं भुम्ना ब्रह्मनानन्तशक्तिना भूतेषु घोररूपेण विशेषो योर्न निवलक्षते मयूपोबृंहित्वं भुम्ना ब्रह्मनानन्तशक्तिना भूतेषु घोररूपेण विशिष्ये शूर्नेव लक्षते जथोर्नो नाभिर्हृदयाद् ऊर्णाम् उद्वमति मुखाद् आकाशाद् घोषवान् प्राणो मनसा स्पर्शरूपिणा छन्दोमयो अमृतमयोः सहस्रोपदवीं प्रभुः ओङ्काराद् व्यञ्जितो स्पर्शो सरोष्मान्तस्तो भूषितां विचित्रो भासा विततां छन्दोभिश्चतुरुत्तरै अनन्तपारां बृहतीं सृजति आक्षिपते स्वयं गायत्र्यस्मे गणस्तूपो च बृहति पङ्क्तिरेव च त्रिष्टव जगति अतिच्छन्दो हि अत्यष्टति जगद्विराटो एवं विधत्ते किमाचष्टे किं मनोद्दो विकल्पयेत् इति अस्या हृदयं लोके नान्यो मद्भेद कश्चनो मां विधत्वे अभिधत्वे मां विकल्पापो हयते तु अहम् मां विधत्वे अभिधत्वे मां विकल्पापो हयते तु अहम् एतावानो सर्ववेदार्थः शब्दो आस्थायो मां भिदाम् मया मात्रम् अनुदान्ते
प्रतिषिद्धो प्रसीदति इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्यां एकादश स्कंधे श्री भगवद उद्धव संवादे एकोविंश अध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां एकादश स्कंधे द्वाविंशोऽध्याय प्रारंभ। श्री उद्धव उवाच कति तत्यानि विशेषो संख्यात्तान् ऋषिभिः प्रभु नवैकादशो पंचो त्रिण्यात्थो त्वम् इहो सुश्रुमो केचित् षड्विंशतिं प्राहुरपरै पंचोविंशतिं सप्तैके नवषठो केचिच्चत्यार्येकादशा परे केचित् सप्तदशो प्राहु षोडशैके त्रयोदश एतावत्त्वं हि संख्यानां ऋषयो यद्विवक्षया गायन्ति पृथग् आयुष्मन् इदं नो वक्तुमर्हति। श्री भगवान वाचो युक्तञ्च सन्ति सर्वत्रो भासन्ति ब्रह्मणा यथा मयां तदीयां उद्गृह्यो वदतां किंनु दुर्घटं नैतादेवं यथार्थो त्वं यदहं वाच्मि त्वत् तथा एवं विबोधतां हेतुं शक्तयो मे दुरत्तयः जासां व्यतिकरादासीत् विकल्पो वदतां परं प्राप्ते समोदमे उपि इति बाधस्तमनुसम्मति परस्परानुप्रविशात् तत्यानां पुरुषर्षभो पूर्वापर्जो प्रसंख्यानं यथा वक्तुर्विवक्षितम् एकस्मिन् ओपि दृश्यन्ते प्रविष्टानि तरानि च पूर्वोऽस्मिन् वा परस्मिन् वा त्वत्पे त्वत्वानि सर्वशः पौर्वापरजमतोरमीषां प्रसंख्यानाम् अभीप्सतां यथा विविक्तं यद्वक्त्वं गृह्णीमो युक्तिसंभवात् अनादि अविद्वायुक्तस्य अनादि अविद्वायुक्तस्य पुरुषस्वात्मवेदनं सतो न संभवाद् अन्नस्तत्त्वज्ञो ज्ञानदो भवेत् पुरुषेश्वरयोरत्रो न वैलक्षण्यम् अनुमपि तदन्न कल्पना पार्था ज्ञानञ्च प्रकृतिर्गुणः प्रकृतिर्गुणसाम्यं वै प्रकृतेरनात्मनो गुणः सत्यं रजोस्तमो इति स्थित्युत्पत्त्यन्तहेतवः सत्यं ज्ञानं रजो कर्म तमो अज्ञानो मिहोच्यते गुणो व्यतिकरः कालः स्वभावः सूत्रमेव च पुरुषः प्रकृतिर्व्यक्त्यम् अहंकारो नभो अनिलः ज्योतिरापः क्षितिरिति तत्यानि अनुक्तानि मे नव श्रोत्रं त्वग्दर्शनं घ्राणो श्रोत्रं त्वग्दर्शनं घ्राणो जिह्वेति ज्ञानशक्तयुः वाक् पानी उपस्थो पायुआंघ्री
कर्माण्यंगो उभयं मनः शब्दः स्पर्शो रसो गंधो रूपं चेति अर्थो जातयो गोत्युक्ति उत्सर्गो शिल्पानि कर्मायोतनो सिद्धयो सर्गादो प्रकृतिर्हि अस्यो सर्गादो प्रकृतिर्हि अस्यो सर्गादो प्रकृतिर्हि अस्यो कार्यो कारणरूपिणी सत्यादिभिर्गुणैर्धत्ते पुरुषो अव्याक्त इक्षते व्यक्तादयो विकुर्वान धातवो पुरुषेक्षया लब्धभिर्जहा सृजन्ति अण्डं संहतः प्रकृतेर्बलात् सप्तैव धातवो इति तत्रार्था पञ्चोखादयो ज्ञानम् आत्मो उभयाधारस्ततो देहेन्द्रियासवः सप्तैव धातवो इति तत्रार्थः पञ्चोखादयोः ज्ञानम् आत्मो उभयाधारस्ततो देहेन्द्रियासवः षडिति अत्रापि भूतानि पंचो षडहो परहो पुमानो त्वैर्युक्तो आत्मो संभूतै श्रेष्ठेदं समुपाविशत् चत्वारजे वेति तत्रापि तेजो आपो अन्नमात्मनः जातानि त्वैरिदं जातम् जन्मावयो विनः खलु संख्याने सप्तो दशके भूतो मात्रेन्द्रियाणि च पञ्चो पञ्चैको मनसा आत्मा सप्तदशः श्रुतः तद्वत् षोडशो संख्याने आत्मैव मनो उच्यते भूतेन्द्रियाणि पञ्चैव मनो आत्मा त्रयोदश एकादशस्त्व एकादशत्व आत्मासौ महाभूतेन्द्रियाणि च अष्टौ प्रकृतयश्चैव पुरुषश्च नवेति अथो इति नाना प्रसंख्यानम् तत्यानां ऋषिभिः कृतं सर्वं न्याज्यं युक्तिमत्याद् विदुषां किम् अशोभनम् से उद्भव उवाच प्रकृतिः पुरुषश्च उभौ यद्यपि आत्मविलक्षणो अन्य अन्यापाश्रयात् कृष्ण दृश्यते न भिदातयोः प्रकृतौ लक्षते हि आत्मा प्रकृतिश्च तथात्मनि एवं मे पुण्डरीकाक्ष महान्तं संशयं हृदि छेत्तुम् अर्हसि सर्वज्ञो वचोभिर्नयनैर्पुनै एवं मे पुण्डरीकाक्ष महान्तं संशयं हृदि छेत्तुम् अर्हसि सर्वज्ञो वचोभिर्नयनैपुनै तत्तो ज्ञानं हि जीवानां प्रमोषोऽस्ति अत्रो शक्तितः त्वमेव हि आत्मो मायाया गतिं वेत्थो न च परः शिवभगवान् वाच प्रकृतिः पुरुषश्चेति विकल्पः पुरुषर्षभ एषो वैकारिकः सर्गो गुणो व्यतिकरात्मकः ममाङ्गो मायागुणमयी अनेकधा विकल्पबुद्धिश्च गुणैर्विधत्ते
वैकारिको स्त्रिविधो अध्यात्ममेकम अथाधिदैवम अधिभूतमन्यत् दृग् रूपो मार्कं वपुरात्रो रंध्रे परस्परं सिद्धति यः सतोखे आत्मा यदेशाम अपरो यः आद्यः स्वायानुभूत्याखिल सिद्ध सिद्धि एवं तगादि श्रवणादि चक्षुर्जिह्वादि नासादि च चित्तयुक्तं जो असौ गुणक्षोभो कृतो विकारः प्रधानमूलात् महतो प्रसूत जो असौ गुणक्षोभो कृतो विकारः प्रधानमूलात् महतो प्रसूतः अहम् त्रिविद मोह विकल्प हेतुर रैका वैकारिकास्तमशो इन्द्रियं इन्द्रियश्च अगेन जो असौ गुणक्षोभ कृतो विकारः प्रधानमूलात् महतो प्रसूतः अहम् त्रिविद मोह विकल्प हेतुर वैकारिकः स्तमशो इन्द्रियश्च आत्मा परिज्ञानमयो विवादो हि अस्तीति नास्तीति भिदार्थनिष्ठः आत्मा परिज्ञानमयो विवाद हि अस्तीति नास्तीति भिदार्थनिष्ठः व्यार्थयोपि नैवोपरमेत पुंसां मत्तुः परां वित्तो धियां सलोकात् श्री उद्धव वाचो तत्तुः परां वित्तो धियः स्वकृतैः कर्मभिः प्रभु उच्चावचानो यथा देहानो गृह्णन्ति विसृजन्ति च तं मम ख्याहि गोविन्दो दुर्विहि भाव्यम् अनात्मभि न हि एतत् प्रयसो लोके विद्वांसः सन्ति वञ्चितः श्री भगवान् वाचो मनः कर्ममयं नृणाम् इन्द्रियैः पञ्चभिर्युतं लोकालोकम् प्रयाति अन्यो आत्मा तदनु वर्तते धायन मनु अनु विषयानो दृष्टानो बानु श्रुतानथो उद्वत शीदत कर्मतंत्रम स्मृति ही तदनु सम्मति विषयाभि निवेशेन नात्मनं यत् स्मरेत पुनः यान्तो वैर कश्चिद् हेतोर मृत्युरत्यांत विस्मृतिः विषयाभिनिवेशेण नात्मनं यत् स्मरेत पुनः यन्तो वैर कश्चिद् हेतोर मृत्युरत्यांतो विस्मृति जन्मोत्वात्मोतया पुंसः सर्वभावेन भूरिद विषयो स्वीकृतिं प्राहुर यथा स्वप्न मनोरथः स्वप्नं मनोरथं चेत्थं प्राप्तं न स्मरति असौ तत्रो पूर्वमिवात्मनम् अपूर्वं चानुपस्वति स्वप्नं मनोरथं चेत्थं प्राप्तं न स्मरति असौ तत्रो पूर्वमिवात्मनम् अपूर्वं चानुपस्वति इन्द्रियायन् इन्द्रियायन् श्रेष्ठेदम् इन्द्रियायन इन्द्रियायनाश्रेष्ठेदम्
त्रयी विद्धम भाति वस्तुनि बहिरंतर भिदा हेतुर जनो असत जनो कृत यथा नित्यदाहि अंगो भूतानि भवन्ति न भवन्ति च कालेनालक्षवेगेन सूक्ष्मत्वात् तन्न दृश्यते यथार्चिषां स्रोतोस्वाञ्च फलानां वा वनस्पतिः तथैव सर्वभूतानां वयोः अवस्थादयोः कृतः सो अयं दीपो अर्चिषां यद्वद् सतोषां यदिदं जलं सो अयं पुमानीति नैनां मृषा गीर धीर मृषायुषां मा शशु कर्म बीजेन जायते सो ओपि अयं पुमान म्रियते वामरो भ्रांता जथाग्नेर दारु संयुतः निशेको गर्भ जन्मानि बाल्यो कौमार यौवनं वयो मध्यम जरा मृत्यु रीति अवस्थाः स्तनोर्नव एता मनोरथ मयीर हान्यशोचा वचः स्तनु एता मनोरथ मयीर हान्यशोचा वचः स्तनु गुण संज्ञाद उपादत्ते क्वचित् कश्चेद् जहाति च आत्मनः पितृपुत्राभ्याम् अनुमेयौ भवापयौ न भवापायो वस्तूनाम् अभिज्ञोदयलक्षणः तरोर्बीजो विपाक्याभ्याम् जो विद्यानो जन्म संयमौ तरोर्विलक्षणो दृष्टा एवं दृष्टा तनः पृथक् प्रकृतेरेवम् आत्मनम् अभिविच्चाबुध पुमान प्रकृतेरेवम् आत्मानम् अभिविच्चाबुध पुनः पुमान तत्त्वेन स्पर्शो संमूढः संसारं प्रतिपद्यते सत्तो संज्ञाद ऋषिण देवानो रजसा सूरो मानुषान सत्तो संज्ञाद ऋषिण देवानो रजसा सूरो मानुषान तमसा भूतो तिर्यकत्वं भ्रामितो याति कर्मभिः सत्तो संज्ञाद ऋषिण देवानो रजसा सूरो मानुषान तमसा भूतो तिर्यगत्वं भ्रामितो याति कर्मभिः नृत्ततो गायतो पश्यन् यथैवानु करोति तान् एवं बुद्धिगुणान् पश्यन् अनिहो योऽपि अनुकार्यते यथाम्बसा प्रचलता तरवो योऽपि चला इव चक्षुषा ब्रह्ममानेन दृश्यते भ्रमतीव भू यथा मनोरथ धियो विषयानुभवो मृषा स्वप्नो दृष्टाश्च दशार्हो तथा संसार आत्मनः अर्थे हि अविद्यमानेऽपि संशतेर्न निवर्तते ध्यायतो विषयान् अस्यो स्वप्ने अनर्थागमो यथा त
तस्माद् उद्धवो मा भुंक्षो तस्माद् उद्धवो मा भुंक्षो विषयान् असत् इन्द्रियै आत्मा ग्रहणो निर्भातं पशो वैकल्पिकं भ्रमं क्षिप्तो अवमानितो असद्भिः प्रलब्धो असूयितो अथवा ताड़ितो सन्निरुद्धो वा वृत्त्वा वा परिहापितो निष्ठुतो मुत्रितो वाग्वैर्बहुधैवं प्रकम्पितः श्रेयस्कामः कृच्छागतो आत्मन आत्मनम् मुद्धरेत। श्री उद्धव वाचो जथैवं अनुबुद्धेयं वदो न वदतां वरु सुदुस्सहमिमं मन्नु आत्मनि असदतिक्रमं विदुषामोऽपि विश्वात्मनो प्रकृतिर्हि बलीयसि रीते त्वद्धर्मो निरतायन शान्तांस्ते चरणालायन। श्री उद्धव वाचो यथैवम् अनुबुद्धेयं वदो नो वदतां वरो सुदुस्सहमिमां मन्नो आत्मनि असदतिक्रमं विदुषामपि विश्वात्मन् प्रकृतिर्हि बलीयसि रीते त्वद्धर्मानिरतायन शान्त्यांस्ते चरणालयान। इति श्रीमद्भागवजी महापुराण परमहंस संहितायां वैयासिक्याम् एकादश स्कंधे श्री भगवद उद्धव संवादे द्वाविंशोऽध्यायः समाप्तः। अथो श्रीमद्भागवतः महापुराणे परमहंस संहितायां वैयासिक्याम् एकादश स्कन्धे त्रयोविंशोऽध्यायः प्रारम्भः। श्रीभद्रायणीरुवाच स एवम् आशंसितो उद्धवेन भगवद्मुख्येन दशार्हमोक्षः सभाजयन् भृत्वचो मुकुन्दः स्तमाबभासे श्रवणी अभिर्यः। शिवभगवान् उवाच बार्हस्पत्तो स नास्ति अत्रो साधुर्वै दुर्जनेरित्वैः दुरुक्त्वैर्भिन्नमात्मनं यः समाधातुमीश्वरः न तथा तपते विद्वः पुमानुबानिस्तु मर्मगै यथा तुदन्ति मर्मस्था हि असतां पुरुषेष्वभः कथयन्ति महत्पुण्यम् इतिहासम् इहोद्धवो तमहं वर्णयिष्यामि निबोधो सुसमाहितः केनचित् भिक्षुना गीतं परिभूतेन दुर्जनै स्मरता धृतियुक्तेन विपाकं निजकर्मणाम् अवन्तिषु दियः कश्चिद् दासीद् आसीद् आड्वतमः श्रिया अवन्तिषु दियः कोचिद् आसीद् आड्वतमः श्रिया वार्तावृत्तिः कदर्यस्तु कामी लुब्धो अतिकोपनः ज्ञातयो अतिथयस्तस्यो वाङ्मात्रेणाउपेनार्चितः संन्यावसतो आत्मापि काले कामैरनर्चितः दुःशीलस्य कदर्यस्य
दुरिहन्ति पुत्र बांधव दुशीलस्यो कदर्यसो दुर्यं दुशीलस्यो कदर्यसो द्रुह्यन्ते पुत्र बांधव दारा दुहितरो भित्ता विषन्नाचरण प्रियं तस्यैवं यक्षवित्तस्य च्युतस्य उभयो लोकतः धर्मो कामो विहीनस्य चुक्रोधो पञ्चभागिनः तद अवधान अविश्रस्तः पुण्यस्कन्धस्य भूरिद अर्थो ओपि अगच्छन् निधनम् वया बहवायासो परिश्रमः तद अवध्यान विश्रस्त पुण्यस्कन्धस्य भूरिद अर्थोपि अगच्छन् निधनम् बहवायासो परिश्रमः ज्ञातयो जगृहो किञ्चिद् किञ्चिद् दशवो उद्धवो दैवतः कालतः किञ्चिद् ब्रह्मो बन्धोर्निपार्थिवात् स एवं द्रविणे नष्टे धर्मो कामो विवर्जितः उपेक्षितश्च सज्जनैश्चिन्तामापो दुरत्ययं तस्वैवं धयतो दीर्घं नष्टो रायस्तपस्विनः खिद्यतो बाष्पकण्ठस्य निर्वेदः सुमहानभूत् स च अहेदम् अहो कश्चम् वृथात्मा मे अनुतापितः न धर्माय न कामाय यस्यार्थायासो ईदृशः यशो यशस्वीनां यशो यशस्वीनां शुद्ध्यं श्लाघ्या ये गुणिनां गुणः लोभो स्वल्पयोऽपि हितानो हन्ति सित्रोरूपोमिवेप्सितम् अर्थस्य साधने सिद्धे उत्कर्षे रक्षणे व्यये नाशोभो नाशोपोभोगो नाशोपोभोगो आयासोस्त्रासोश्चिन्ता भ्रमोणीणाम् अर्थस्य साधने सिद्धे उत्कर्षे रक्षणे व्यये नाशोपोष भोगो आयासस्त्रासो चिन्त्या भ्रमोणीणां स्तेयं हिंसानृतं दम्भः कामो क्रोधोस्मयो मदः भेदो वैरामो विश्वासः संस्पर्धा व्यसनानि च एते पञ्चोदशानर्था हि अर्थमूला मतानृणाम् तस्माद् अनर्थम् अर्थार्थम् अर्थाख्यम् श्रेयो अर्थी दुरतः स्त्यजेत् भिद्यन्ते भ्रातरो दारः पितरो सुहृदस्तथा एकः स्निग्धः काकिनीना शद्दो सर्वे अरयोः कृतः अल्पेन अल्पीयसा हियेते अर्थे अर्थेना अल्पीयसा हियेते अर्थेनाल्पीयसा हियेते संरब्धा दीप्तमन्नवः त्यजन्ति आशु स्पृधो घ्नन्ति सहसोत्सृज्यो सुहृदं लब्ध्वा जन्मामरोपार्थं लब्ध्वा जन्मामरोपार्थं मनुष्यं तद्विजाग्रतां तदनादृतो ये स्वार्थं घ्नन्ति जान्ति अशुभां गतिं सर्गापवर्गयोर्दारं प्राप्यो लोकमिमां पुमान् द्रविणे को अनुसज्येतो मर्तो अनर्थस्यो धामनि देवर्षि पितृभूतानि
ज्ञातिनो बंधुंश्चो भागिनः सं विभज्यो चात्मनं यक्षो वित्तः पतति अधो। देवर्षि पितृभूतानि ज्ञातिनो बंधुंश्च भागिनः असं विभज्यो चात्मनं यक्षो वित्तः पतति अधः। अर्थो व्यार्थे हया अर्थो व्यार्थो व्यर्थयार्थे हया व्यर्थयार्थे हया वित्तं प्रमत्तशो वयोबलं कुशला जेन सिद्धन्ति जठरो किं नु साधये कस्माद् संक्लिश्यते विद्वान् व्यार्थयार्थो हया सकृत् कस्यचित् मायया नूनं लोकोऽयं सुविमोहितः किं धनैर्धनो द्वैर्वा किं कामैर्वा कामद्वैरुतो मृत्युनाग्रस्वमानशो कर्मभिर्बोतो जन्मदै नूनं मे भगवान् तुष्टः सर्वदेवमयो हरिः जेनो नीतदशामेतां निर्विदस्यात्मनः प्रभः। नूनं मे भगवान् तुष्टः सर्वदेवमयो हरिः जेनो नीतो दशामेतां निर्विदस्यात्मनः प्रभः। सो अहम् कालावशेषेण सो अहम् कालावशेषेण शोषयिष्ये अङ्गमात्मनः अप्रमत्तो अखिल स्वार्थे यदि सात् सिद्धो आत्मनि तत्रो माम् अनुमोदेरन् देवाः त्रिभुवनेश्वरः मुहूर्तेन ब्रह्मलोकं खचाङ्गः समसाधयत्। श्री भगवान् उवाच इति अभिप्रेत्तो मनसा हि आवन्तो द्विजोत्तमः उन्मुच्य हृदयग्रन्थेन शान्तो भिक्षुरभूत्मुनिः स चचारो महिमेतां संयतात्मेन्द्रियानीलः भिक्षार्थं नगरो ग्रामानो असंयो अलक्षीत अविशत् तं वै प्रोवयसं भिक्षुम् अवधूतम् असज्जना दृष्ट्वा पर्यभवन् भद्रो बहुविभिः परीभूतिभिः केचित्त्रिवेणुं जगृहुरेके पात्रं कमण्डलुं पीठं चैके अक्षसूत्रं च गन्थां चीर्णानि केचन प्रदाय च पुनस्तानि दर्शितान्नाददूर्मुनेः अन्नं च भक्ष्य सम्पन्नं भुञ्जानशो सरित्वटे मुत्रयन्ति च पापिष्ठः स्थिवन्ति अशो च मूर्धनि यतो वाचं वाचयन्ति तारयन्ति न भक्ति च तर्जयन्ति अपरे वाग्भिः स्तेनो अयम् इति वादिनः यतो वाचं वाचयन्ति तारयन्ति न भक्ति चेत् तर्जयन्ति अपरे वाग्भिः स्तेनो अयम् इति वादिनः बध्नन्ति रज्ज्वा त्वं केचिद् बद्धतां बद्धताम् इति क्षेपन्ति एके अवजानन्तो एषो धर्मोद्धयसठः क्षीणो वृत्तो इमां वृत्तिम् अगृहीत् स्वजनो युज्झितः। अहो अहो एषो महासारो धृतिमानो गिरिराडिवो मौनेन साधयति अर्थं भगवद्दृढनिश्चयो
इति एके विहासन्ति एनम एके दुर्वातयन्ति च त्वं बबन्धु निरु रुधुर यथा किरणकं द्विजम् एवं स भौतिकं दुःखं दैविकं दैहिकं च तत् इति एके विहासन्ति एनम एके दुर्वातयन्ति च इति एके इत्येके इति एके फाइनल इति एके विहासन्ति एनम एके दुर्वातयन्ति च तं बबन्धुर् निरु रुधुर यथा किरणकं द्विजम् एवं स भौतिकं दुःखं दैविकं दैहिकं च यत् भोक्तव्यं आत्मनो दिष्टं प्राप्तं प्राप्तं अबुद्धत परिभूतो इमां गाथां अगायतो नराधमै पातयद्भिषधर्मस्थो धृतिमास्थायो सात्विकीं परिभूयो इमां गाथाम् अगायतो नराधमै पातयद्भिषधर्मस्थो धृतोमास्थायो सात्विकीं द्विजोवाचो नायं जनोमि सुखदुःखहेतुर्न देवतात्मा गोकर्मकालः सिद्धिजोवाचो नायं जनोमि सुखदुःखहेतुर्न देवतात्मा गोकर्मकालः मनः परं कारणं माम् अनन्ति संसार चक्रम परिवर्तयेत् यत् मनो गुणान् वैसृजते बलीयः ततस्य कर्माणि विलक्षणानि शुक्लानि कृष्णानि अथो लोहितानि तेभ्यो तेभ्यो सवर्णा श्रितयो भवन्ति अनीहो आत्मा मनसा समीहता हिरण्मयो मत्सखो उद्विचष्टे मनः स्वलिङ्गं परिगीय कामान् जुषन् निबद्धो गुणसङ्गतो असौ दानं सधर्मो नियमो जमश्च श्रुतश्च कर्माणि च सदो सद्वृतानि दानं सधर्मो नियमो जमश्च श्रुतांच कर्माणि च सद्व्रतानि सर्वे मनोनिग्रहो लक्षणान्तः परो हि योगो मनसो समाधिः समाहितं यस्य मनः प्रशान्तं दानादिभिः किं वदो तस्य कृत्वम् असंयतं यस्य मनो विनश्याद् दानादिभिश्चेत् अपरं किमेभि मनो वसे अन्ये हि अभवन् स्म देवा मनश्च नान्यस्यो वशं समेति भीष्मो हि देवः सहसः सहीयान् जुञ्याद् वसे त्वं साहि देवदेव मनो वसे अन्ये हि अभवन् स्म देवा मनश्चो नान्यस्यो वशं समेति भीष्मो हि देवः सहसो सहीयान् जुञ्याद् वसे त्वं स मनो वसे अन्ये हि अभवन् स्म देवा मनश्चो नान्यस्यो वशं समेति भीष्मो हि देवः सहसः सहीयान्
जुंजाद बसे तं दुर्जयम शत्रुम अशय वेगम अरुन्तुदम तन्नो विजित केचित् कुर्वन्ति असाद विग्रहमत्र मर्त्वैर मित्राणि उदासीन रिपूर्णो विमूढ़ देहं मनुमात्रमिमं गृहीत्वा ममाहमिति अन्धधियो मनुष्यः एषो अवो मन्नो अयमिति भ्रमेण दुरन्तपारे तमसि भ्रमन्ति देहं मनुमात्रमिमं गृहीत्वा ममाहमिति अन्धधियो मनुष्यः एषो अहम् अन्यो अयम् इति भ्रमेण दुरन्तपारे तमसि भ्रमन्ति जानास्तु हेतुः सुखदुःखयोश्चेत् जनास्तु हेतुः सुखदुःखयोश्चेत् किमात्मनश्चात्रो हि भौमयोस्तत् जिह्वां क्वचिद् सन्दोषति सद्भिस्तद्वेदनायां कतो मायां कुप्येत् जनास्तु हेतुः सुखदुःखयोश्चेत् किमात्मनश्चात्रो हि भौमयोस्तत् जिह्वां क्वचित् सन्दोषति स्वद्भिस्तद्वेदनायां कतमायकुप्येत् दुःखस्य हेतुर्यदि देवतः दुःखस्य हेतुर्यदि देवतास्तु किमात्मनस्तत्र विकारयस्तत् जदंगो मंगेन निहन्नते क्वचित् क्रुद्धेत कस्मै पुरुषः सदेहे दुःखस्य हेतुर्यदि देवतास्तु किमात्मनस्तत्र विकारयस्तत् जदांगो मंगेन निहन्नते क्वचित् क्रुद्धेत कस्मै पुरुषः स्वदेहे आत्मा यदि साद सुख दुःख हेतुः किम् अन्यतः स्तत्रो निजो स्वभावः आत्मा यदि साद सुख दुःख हेतुः किमन्यतः स्तत्रो निजो स्वभावः नहि आत्मनो अन्यत् यदि तत्मृषा सत् क्रुद्धेत कस्मात् न सुखम् न दुःखम् गृहानिमित्तं सुखदुःखयश्चेत् किमात्मनो अजस्सो जनस्यते वै गृहैर्गृहस्वैव वदन्ति पीडां क्रुद्धेत कस्मै पुरुषस्ततो अन्यः कर्मास्तु हेतुः सुखदुःखयोश्चेत् किमात्मनः स्तब्धि जडाजडत्वे देहो त्वचित् पुरुषो अयम् सुपर्णो क्रुद्धेत कस्मै नाहि कर्ममूलम् कालस्तु हेतुः सुखदुःखयोश्चेत् किमात्मनः स्तत्रो जदात्मको असौ नाग्निर्हि तापो न हिमस्तत्सत् क्रुद्धेत कस्मै न परः सदन्दम् न केनचित् क्वापि कथञ्चनाशो द्वन्द्वोपो रागः परतो परस्य यथा अहमः संस्कृतिरूपिणः स्वाद् एवं प्रबुद्धो न विभेति भूतै एतां स अस्थायो परात्मनिष्ठामध्यासितं पूर्वतमैर्महर्षिभिः
अहम तरिष्वामी दुरंत पारम तमो मुकुंदांग्री निषेव इव से भगवान वाचो निर्विद्यो नष्टो द्रोविण गतक्रम प्रवज्जो गां पर्यटमान इत्थम निराकृतो असद्भिरोपी स्वधर्माद् अकंपितो अमुम मुनीर आहो गाथम सुखो दुःख प्रदो नान्यो पुरुषो स्वात्मो विभ्रमः मित्रो दासीन अरिपवः संसारहस्तमसः कृतः तस्मात् सर्वात्मना तातु निगृहानो मनो धिया मया वेशितया युक्तो एतवानो योगसंग्रह य एतां भिक्षुणा गीतां ब्रह्मनिष्ठां समाहितः धारयन् श्रावयन् श्रृण्वन् दन्द्वैर्नैवाभिभूयते इति श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां एकादश स्कंदे श्री भगवत उद्धव संवादे भिक्षु गीता नाम त्रयोविंश अध्यायः समाप्तः। अथो श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां एकादश स्कंदे चतुर्विंश अध्यायः प्रारंभः। श्री भगवान वाचो अथो ते सं प्रवक्ष्यामि संख्यं पूर्वैर्विनिश्चितम् यद् विज्ञानोपमान सद्दो जह्याद् वैकल्पिकं भ्रमम् आसेज ज्ञानमथो अर्थो एकोमेवा विकल्पितं यदा विवेको निपुना अदु कृतयुगे अजुगे तन्मया फलरूपेण केवलं निर्विकल्पितं वाङ्मनो अगचरं सत्यं दिधा समभवत् बृहत् तयोरेकोतरो हि अर्थः प्रकृतिः सो उभयात्मिका ज्ञानं त्वान्योतमो भावः पुरुषो सो अभिधीयते तमो रजः सत्यमिति प्रकृतेरभवन् गुणः मया प्रक्षोभ्यमानाय पुरुषानुमतेन च तेभ्यो समभवत् सूत्रं महान् सूत्रेण संयुतः ततो विकुरवतो यातो जो अहंकारो विमोहनः वैकारिकस्तैजसश्च तामसश्चेति आहो त्रिविद् तन्मात्रेन्द्रियो मनसा कारणं चिद् अचिद्मयः अर्थोस्तन्मात्रिकात् जज्ञे तमसाद् इन्द्रियाणि च तैयसाद् देवता आसन् एकादशो च वैकृत्वात् मया संचोदिता भावः सर्वे संहत्वकारिणः अण्ड्यम् उत्पादयामासूर् ममायोतनमुत्तमम् तस्मिन् अहम् समोभवम् अण्डे सलील संस्थितौ ममोनाभ्याम् अभूत् पद्मम् विश्वाख्यं तत्रोचात्मभु सोऽसृजत् तपसा युक्तो रजसा मदनो गृहात् लोकान् सपालान् विश्वात्मा भूर्भुवः स्वर् इति त्रिधा देवानामोको आसीत्
देवानामुकु आसित स्वार्भूतानांचो भुवः पदम मर्ता दिनांचो भूर्लोको सिद्ध्यानां त्रितायात परम अधो असुरानां नगानां भूमेरुको असृजत प्रभु त्रिलोक्यां गतयोः सर्वः कर्मणां त्रिगुणात्मकं कर्मणां त्रिगुणात्मनं जोगस्य तपसश्चैव नाशस्य गतयो अमलः महर्जनो तपः सत्यं भक्तियोगस्य मद्गतिः मया कालात्मना धात्रा कर्म युक्त मिदं जगत् गुणः प्रवाहो एतस्मिन् उन्नमज्जति निमज्जति अनुर्बृहत्कृशः स्थूलो जो अनुर्बृहत्कृशः स्थूलो यो यो भावः प्रसिद्धति सर्वयोऽपि उभयो संयुक्तः प्रकृत्वा पुरुषेण च यस्तु यस्यादिरन्तस्य यस्तु यस्यादिरन्तस्य स वै मध्वं च तस्सो सन् विकारो व्यवहारार्थो विकारो व्यवहारार्थो यथा तुयस्य पार्थिवः यदुपायो पूर्वस्तु भावो विकुरुते अपरम् जदुपायो पूर्वस्तु भावो विकुरुते अपरम् आदिरन्तो यदा यस्सो तत्सत्यम् अभिधीयते प्रकृतिर्यासोपादानम् अधारो पुरुषः परः सतो अभिव्यञ्जकः कालो ब्रह्म तत्त्रितयो अन्तु अहम् सर्गः प्रवर्तते तावत् पूर्वापर्येन नित्यशः महान् गुणो विस्वर्गार्थः स्थित्वान्तो यावदीक्षणम् विराणमायासाध्यमानो लोको कल्पो विकल्पकः पञ्चत्वायो विशेषायो कल्पते भुवनैषः अन्ये प्रलीयते मर्तम् अन्यं धानासु लीयते धना भूमौ प्रलीयन्ते भूमिर्गन्धे प्रलीयते अप्सु प्रलीयते गन्ध आपश्चु आपश्च स गुणे रसे अपश अप्सु अप अगेन अप्सु प्रलीयते गन्ध आपश्च स गुणे रसे लीयते योति अप्सु प्रलीयते गन्धो आपश्च स्वगुणे रसे लीयते ज्योतिषी रसो ज्योतिरूपे प्रलीयते रूपं वायु स च स्पर्शे लीयते सोऽपि शाम्बरे अम्बरं शब्दो तन्मात्रे इन्द्रियाणि स्वजोनिषु योनिर्वैकारिके सौम्यो लीयते मनसि ईश्वरे शब्दो भूतादिम् अपि इति भूतादिर्महति प्रभुः स लीयते महान् स्वेषु गुणेषु गुणवत्तमः ते अव्यक्ते सम्प्रोलीयन्ते तत्काले लीयते अव्यये कालो मया मयि जीवे जीवो आत्मनि मयि अजे आत्मा केवलो आत्मस्थो विकल्पापायलक्षणः एवम् अन्वीक्षिकमानस्यो कथं वैकल्पिको भ्रमः
मनसो हृदि तिष्ठेत बमनी बारकोदयितम एषो सांख्यो विधि प्रत्यहो संशयो ग्रंथि भेदन प्रतिलोमानुलोमाभ्याम परावरुद्धशामया इति श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिकां एकादश स्कंदे श्री भगवद उद्धव संवादे शंखो योग नामो चतुर्विंशो अध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिकां एकादश स्कंदे पंचविंशो अध्यायः प्रारंभः। श्री भगवान उवाच गुणानां असमिश्राणां श्री भगवान उवाच गुणानां समिश्राणां श्री भगवान उवाच गुणानां असमिश्राणां पुमान जेनो वा भवेत् तन्मे पुरुषो वर्जेदम् उपाधारयो संसतु समोदमस्तितिक्षेक्षा तपः सत्यं दयाश्रितिः तुष्टिस्त्यागो अस्पृहा श्रद्धा ह्रीर्दयादिः सान्निवृत्तिः कामो इहा मदोत्तृष्णा दम्भो आशीर्भिदा सुखम् मदोत्साहो यशो प्रीतिर् हास्यं वीर्यं बलोद्यमः क्रोधो लोभ अनृतं हिंसा जाचय्या दम्भः क्रमः कलिः शोको मोहो विषादार्ती निद्राशा भीरनुद्यमः सत्त्वशो रजसश्चैतः तमसश्चानुपूर्वशः वृत्तयो वर्णितो प्रायः सन्निपातं मथो शृणु सन्निपातस्तु अहमिति ममेति उद्धवो या मतिः व्यवहारः सन्निपातो मनोमत्रेन्द्रिया सुभिः धर्मे चार्थे च कामे च जदासु परिनिष्ठितः गुणानां सन्निकर्षो अयम् श्रद्धारति धनावः प्रवृत्ति लक्षणे निष्ठा पुमानो जर्हि गृहाश्रमे स्वधर्मे चानुतिष्ठेत गुणानां समितिर्हि सा पुरुषः सत्तु संयुक्तम् अनुमियाच्छदा दिवि कामादिभिरजो युक्तम् क्रोधाद्वैस्तमसा युतम् यदा भजति मां भक्ता निरपेक्षः स्वकर्मभि तं सत्त्वप्रकृतिं विद्वात् पुरुषं स्त्रियमेव वा जदा आशिषो आशासो मां भजेतो स्वकर्मभि त्वं रजो प्रकृतिं विद्वात् हिंसाम् आशासताम् असम जदा आशिषो आशासो मां भजेतो स्वकर्मभि त्वं रजो प्रकृतिं विद्वात् हिंसाम् आशासो तामसं सत्यं रजस्तमो इति गुणा जीवसो नैव मे चित्तया जैस्तु भूतानां सज्जमानो निबद्धते जदेतरो जयेत् सत्यं भास्वरं विशदं शिवम् तदा सुखेन युज्येत धर्मो ज्ञानादिभिः पुमान जदा जयेत् तमः सत्यं रजः संयम भिदाचलम् तदा दुःखेन युज्येत कर्मणा जससा श्रिया जदा जयेत् रजस
रजः सत्यं तमो मूढ़ं लयं जडं जुज्जेहेतो शोकमोहाभ्यां निद्रया हिंसया हसया यदा चित्तं प्रसीदेत इंद्रियाणाञ्च निर्वृत्ति देहे अहयम् मनु असंज्ञम् तत्सत्यं विद्धि मत्पदं विकुर्वन् क्रियया चाधीरनिवृत्तिश्च चेतसं गात्रा शास्थं मनुभ्रांतं रजो एतैर्निशामय सीदच्चित्तं विलीयेत चेतसो गृहणीयक्षमं मनो नश्चं तमो ग्लानिः स्तमस्तद् उपोधारयो एधो माने गुणे सत्वे देवानां बलो मेधते असूराणां च रजसे तमसि उद्धवो राक्षसां सत्याजागरणं विद्याद्रजसा स्वप्नमादिशेत् पुष्पस्रापं तमसा यन्तुर्जस्तूरियं त्रिषु सन्ततम् उपरि गच्छन्ति सत्येन ब्रह्मणा जनः तमसाधो अधो आमुख्याद् रजसान्तरोचारिणः सत्ये प्रलीनः स्वार्यान्ति नरो लोकं रजोलयः तमोलयांस्तु निरयं जान्ति ममेवो निर्गुणः मदर्पणं निष्फलं वा स्वात्विकं निजकर्म तत् राजसं फलो संकल्पं हिंसा प्रयादि त्वामसं कैवल्यं सात्विकं ज्ञानं रजो वैकल्पिकं च तत् कैवल्यं सात्विकं ज्ञानं रजो वैकल्पिकं च यत् प्राकृतं तमसं ज्ञानं मन्निष्ठं निर्गुणं स्मृतं वनं तु सात्विको वासो गामो राजसोच्यते तामसं दूतसदनं मन्निकेतनस्तु निर्गुणं सात्विकः कारको असंगी सात्विकः कारको असंगी रागान्धो राजसः श्रुतः तामसः श्रुतिर्बिभ्रष्टो निर्गुणो मदपाश्रयुः सात्विक्याद्धात्विके सध्या कर्मो श्रद्धा तु राजसि तमोषि अधर्मेजा श्रद्धा मत्सेवयान्तु निर्गुणा पथं पूतो मनायः स्तम आहार्यं सात्विकं श्रुतं राजसंचेन्द्रिय प्रेष्ठं तामसंचा कीर्तिदा शुचि सात्विकं सुखमात्मत्वं विषयोत्थन्तु राजसं तामसं मोहोद्वैनत्वं निर्गुणं मदपाश्रयं द्रव्यं देशः फलं कालो ज्ञानं कर्म च कारकः श्रद्धावस्था कृतिर्निष्ठा त्रैगुणः सर्व एव हि सर्वे गुणमया भावः पुरुषाव्यक्तोऽधिष्ठितः दिष्टं श्रुतम् अनुध्यातं बुद्ध्या वा पुरुषर्षभ एतः संसृतयुः पुंसो गुणो कर्म निबन्धनः जेने मे निर्जितः सोम्यो गुणा जीवेन चित्तजा
भक्ति योगेना मनिष्ठो मद्भावायो प्रपद्यते तस्माद् देहमिमं लब्ध्या तस्माद् देहमिमं लब्ध्या ज्ञान विज्ञान संभवम् गुणसंज्ञं विनिर्धूयो मां भजन्तु विचक्षणः निःसंगो मां भजेत् विद्वानो प्रमत्तो जितेन्द्रियः निःसंगो मां भजेत् विद्वान् अप्रमत्तो जितेन्द्रियः रजोस्तमस्याभिजयेत् सत्यसंसेवया मुनिः सत्त्वं चाभिजयेत् युक्तो नैरपेक्षेण शान्तिः संपद्यते गुणैर्युक्तो जीवो जीवं विहाय मां जीवो जीवो विनिर्मुक्तो गुणैश्चाशयोसंभवै मयैव ब्रह्मणा पूर्णो न बहिर्नान्तरश्चरेत् इति श्रीमद्भागवते महापुराणे परमहंस संहितायां वैयासिक्यां एकादशस्कन्धे श्रीभगवद उद्धव संवादे पंचोविंशोऽध्यायः समाप्तः। अथो श्रीमद्भागवते महापुराणे परमहंस संहितायां एकादशस्कन्धे षडोविंशोऽध्यायः प्रारम्भः। श्री भगवान् वाचो मन लक्षणमिदं श्री भगवान् वाचो मन लक्षणमिदं कायं लब्धामद्धर्मो आस्थितः आनन्दं परमात्मनं आत्मस्थं समुपैति मां गुणमय्या जीवजन्या विमुक्तो ज्ञाननिष्ठया गुणेषु मायामात्रेषु दृश्यमानेषु अवस्थुतः वर्तमानोऽपि न पुमानो युज्यते अवस्तुभिर्गुणैः संज्ञं न कुर्याद् असतां शृष्णोदरो रात्रिपां क्वचित् तस्यानुगहस्तमसि अन्धे पतति अन्ध्यानुगान्धवत् वैलहो समडाडिमां गाथामगायतो बृहस्रवः पूर्वोऽसि विरहाद् मह्यनो निर्विन्नः शोको संयमे त्यक्त्वात्मनं व्रजन्तीं ताङ्नग्नम् उन्मत्तवद् नृपः विलोपन् अन्नगाद् जाये घोरे तिष्ठेति विक्लवः कामानो अतिप्तो अनुजुसन् खुल्लकानो वर्षो जामिनी न वेदो यान्तिर्नायान्ति ऊर्वशाकृष्टचेतनः कमानो अतृप्तो अनुजुसन् खुल्लकानो वर्षो जामिनी न वेदो यान्तिर्नायान्ति ऊर्वशाकृष्टचेतनः। ओइलो वाचो अहो मे महो विस्तारः कामो कस्मलचेतसः देव्या गृहीतकण्ठस्य नायुः खण्डा इमे श्रिता नाहं वेदाभिनिर्मुक्तः सूर्यौ अभूदितो मूया नाहं वेदाभिनिर्मुक्तो सूर्यौ अभूदित अमुआ मुचीतो वर्षपुगानां बताहानि गत्वान्नुत अहो मे आत्मसन्मोहो अहो मे आत्मसन्मोहो जेनात्मा जसितां कृतः क्रीडामेघश्चक्रवर्ती नरो देवो शिखामणिः सपरिच्छद् आत्मनां
हित्वा त्रिणोमिवेश्वरम यान्ति स्त्रियञ्चान्नगमम् नग्नो उन्मत्तवद् रुदन् कुतोस्तस्यानुभावः सत् तेजो ईषत्वमेव वा जो अनुगच्छं स्त्रियं यान्तिं खरवाद् पादताडितः किं विद्वया किं तपसा किं त्यागेण श्रुतेन वा किं विविक्तेन मौनेन स्त्रीभिर्यस्य मनुहृतं स्वार्थोस्वाकोविदं धिङ्मान् मूर्खं पण्डितमानिनं जो अहम् ईश्वरतां प्राप्तो स्त्रीभिर्गोखरो वर्जितः सेवतो सेवतो वर्षपुगानो मे सेवतो वर्षपुगानो मे उर्वश्या अधरासवं न त्रिपत्वात्मभू कामो बन्नेराहुतिभिर्यथा पुंश्चाल्यापोहृतं चित्यं को नु अन्नो मोचितुं प्रभुः आत्मा रामेश्वरो मृते भगवन्तं मधुक्षयं बोधितस्वापि देव्या मे शुक्तवाक्येन दुर्मतिः मनोगतो महामोहो नापो याति अजितात्मनः किम् एतया नो अपकृतं रज्ज्वा वा सर्पचेतसः द्रष्टुः सरूपा विदुषो जो अहं यद् अजितेन्द्रियः क्वायं मलियसः कायो दौर्गन्ध्याद्यात्मको असुचिः क्व गुणः सोमनस्वाध्यायः आध्यास अविद्या कृतः पित्रोः किं स्वं नु भार्यायाः स्वामीनो अग्ने स्वगृध्वयो किम् आत्मनः किं सुहृदाम् इति जो नावसीयते तस्मिन् कलिवरे अमेध्ये तस्मिन् कलिवरे अमेध्ये तुच्छनिष्ठे विसर्जते अहो सुभद्रं सुनसं सुस्मितञ्च मुखं स्त्रियः त्वं मांसो रुधिरस्नायु मेदो मय्यास्ति संहतौ बिन्मूत्रो पुये रमतां क्रिमिणां कियदन्तरम् तथापि नोपसज्जेत स्त्रीषु स्त्रैणेषु चार्थवित् विषयेन्द्रियसंयोगाद् मनः क्षुभति नान्यथा अदृष्टाद् अश्रुतत्वात् भावाद् न भाव उपजायते अदृष्टाद् अश्रुताद् भावाद् न भाव उपजायते असंप्रयुञ्जतः अगेन अदृष्टाद् अश्रुताद् भावाद् न भाव उपजायते असंप्रयुञ्जतः प्राणानो सम्मति स्थिमितां मनः तस्माद् संगः न कर्तव्यः स्त्रीषु स्त्रैणेषु चेन्द्रियै विदुषां चापि अविश्रब्ध षडो वर्गः किमु मादृशाम् श्री भगवान् वाचो एवं प्रगायन् नेपो देवदेवः स उर्वशी लोकमथो विहायो आत्मानम् आत्मनि अवगम्यो मां वै उपारमज ज्ञानो विधूतमोह श्री भगवान् वाच एवं प्रगायन् नृपो देवदेवः स उर्वशी लोकमथो विहायो आत्मानम् आत्मनि अवगम्यो मां वै उपारमज ज्ञानो विधूतमोह ततो दुस्सङ्गमसृज्यो सत्सु सज्जित बुद्धिमान् सन्तो एवाश्च चिन्तन्ति मनोव्यासङ्गमुक्तिभिः
संतु अनोपेक्षा मच्चित्ता प्रशांता समदर्शिण निर्ममा निरहंकारा निर्दंदो निष्परिग्रह तेषु नित्यं महाभागो महाभागेषु मत्कतः संभवन्ति हि त्वानृणां जुषतां प्रपूनन्ति अघं ताजे शृण्ति गायन्ति हि अनुमोदन्ति चादृता मत्परः श्रद्धा श्रद्धोधानस्यो मत्परः श्रद्धोधानस्यो भक्तिं विन्दन्ति मे ते मयि अगेन ताजे शृण्ति ता अगेन ताजे शृण्ति गायन्ति हि अनुमोदन्ति चादृता मत्परः श्रद्धोधानस्यो भक्तिं विन्दन्ति ते मयि भक्तिं लब्धवतो साधो किम् अन्यद् अवशिष्यते मयि अनंत गुणे ब्रह्मण्यानन्दानुभवात्मनि भक्तिं लब्धवतो साधो किम् अन्यद् अवशिष्यते मयि अनंत गुणे ब्रह्मण्यानन्दानुभावात्मनि जथोपोश्रयमानस्यो भगवन्तं विभावसुं सीतं जथोपोश्रयमानस्यो भगवन्तं विभावसुं सीतं भयं तमो अप्येति साधुनोः संसेवतस्तथा निमज्जो उन्मज्जतां घोरे भवाद्धौ परमायनं निमज्जो उन्मज्जतां घोरे भवाद्धौ परमायनं संतो ब्रह्मविदः शान्तः नोर्दीडे वाप्सु मज्जताम् अन्यं हि प्राणिनां प्राणो आर्तानां स्वर्णन्तु अहं धर्मो वित्तं नृणां प्रेतो संतो अर्वागु बिभतु अरणं संतो दिशन्ति चक्षुंसि बहिरर्को समुत्थितः देवता बान्धवा संतो संतो आत्माहमेव च वैतसेनहस्ततो अप्येवम् वैतसेनहस्ततो अप्येवम् उर्वशालोकनिष्प्रियः मुक्तसङ्गो महिमेतां आत्मा रामश्चारुः इति श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिकामेकादशस्कन्धे श्रीमद्भागवत उद्धव संवादे वैलो गीतं नाम षोडशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिकाम् एकादशस्कन्धे सप्तविंशोऽध्यायः प्रारम्भः। से उद्धवाच क्रियायोगं समाचक्षो भवदाराधनं प्रभु यस्माद् त्वं जे यथार्चन्ति सत्त्वतः सत्त्वतर्षभो एतद्वदन्ति मुनयो मुहुर्निःश्रेयसं नृणां नारदो भगवान् व्यासो आचार्यो अङ्गीरसोऽश्रुतः निःश्रितं ते मुखाम्बोयान् यदाहो भगवान् अजः पुत्रेभ्यो भृगुमुखेभ्यो देव्यै च भगवान् भवः एतद्वै सर्ववर्णानाम् आश्रमाणाञ्च सन्मतं श्रेयसाम् उत्तमं मन्ये स्त्रीशूद्राणाञ्च मानद एतद् कमलपत्राक्षो कर्मबन्धो विमोचनं
भक्तायो चानुरक्तायो ब्रूहि विश्वेश्वरेश्वर। श्री भगवान वाचो नहि अन्तो अनंत पारस्यो कर्म कांडस्यो च उद्धवो संक्षिप्तं वर्णयिष्यामि यथावद् अनुपूर्वशः। वेदैकः स्तान्त्रिको वैदिकः स्तान्त्रिको मिश्रो इति मे त्रिविदो मखः। त्रयानाम् इप्सिते नैव विधीनामां समर्चयित् यदा सनिगमेण उक्तं द्विजत्वं प्राप्पुरुषः। यथा ययेत मां भक्त्या श्रद्धया तन्निबोधमे अर्चयाम अर्चयाम स्थंडिले अग्नौ अर्चयाम स्थंडिले अग्नौ बासुर्ये बाप्सु हृदि द्विजः द्रव्येण भक्ति युक्तो अर्चेत स्वगुरुं मामयाय। अगेन अर्चायां स्थंडिले अग्नौ बासुर्ये बाप्सु हृदि द्विजः द्रव्येण भक्ति युक्तो अर्चेत स्वगुरुं माम अमायाय। पूर्वं स्नानं प्रकुर्वीतो धौतो दन्तो अंगो शुद्धये उभयैरोपि च स्नानं मन्त्रैर् मृदो गहनादिना सन्धोपास्तादि कर्माणि वेदेनाचोदितानि मे पूजां त्वयि कल्पयेत् सम्यक् संकल्पो कर्म पावनिम्। शैली दारुमयी लौही लेप्या लेख्या च सैकिति मनोमयी मणिमयी प्रतिमाष्टो विधाश्रिता चला चलेति द्विविधा प्रतिष्ठा जीवमन्दिरम् उद्वासावाहने नस्तः स्थिरायु स्थिरायाम् उद्धवो उद्धवाचने। चला चलेति अगेन चला चलेति द्विविधा प्रतिष्ठा जीवमन्दिरम् उद्वासावाहने नस्तः स्थिरायाम् उद्धवार्चने। अस्थिरायां विकल्पः स्वात् स्थंडिले तु भावयेद् द्वयं स्नपनं तु अभिलेपायाम् अन्यत्र परिमार्जनं द्रव्यैः प्रसिद्धैर्मद्यागः प्रतिमादिषु अमायिनः भक्तस्य च यथा लब्धैर् हृदि भावेन चैव हि स्नानालंकरणं प्रेष्टं अर्चयामेव तु उद्धव। स्थंडीले तत्त्वविन्यासो बन्ह्यां वाज्यप्लुतं हविः स्नानालंकरणं प्रेष्टं अर्चयामेव तु उद्धव। स्थंडीले तत्त्वविन्यासो बन्ह्यावज्याप्लुतं हविः सूर्ये चाभहरणं पृष्ठं सलिले सलिलादिभिः श्रद्धयोपाहृतं पृष्ठं भक्तेन मम वार्योऽपि भूरि अपि अभक्तो उपहृतं न मे दोषाय कल्पते गन्धो धूपः सुमनसो दीपो अन्याद्दञ्च किं पुनः शुचिः संहृतो सन्त्यारः प्राग्दर्भै कल्पितासन आसनो प्रागुदोग वार्चेद् अर्चायान्तु सन्मुखः कृतन्यासः कृतन्यासं मदर्चां पाणिनां वृजेत् कलशं प्रक्षोणीयञ्च यथावद् उपोषाधयेत् तदद्भिर्देव जजनं द्रव्यान्यात्मनमेव च प्रक्षोपत्राणि त्रिण्याद्भिस्त्रैस्त्रैर्द्रव्यैश्च साधयेत् पाद्यार्घाच्चमनीयार्थं
त्रीणि पात्राणि दैशिकः हृदा श्रेष्णार्थो शिखया गायत्रा चाभिमन्त्रयेत् पिण्डे वायु अग्नि संशुद्धे हृत् पद्मस्था परं ममो अन्वीं जीवकलां धायत् ना धायत् ना दान्ते सिद्धभावितं पिण्डे वायुवाग्नि संशुद्धे हृत् पद्मस्थां परां ममो अन्वीं जीवकलां धायत् ना दान्ते सिद्धभावितं तयात्मभूतया पिण्डे व्याप्ते सम्पूज्योतन्मयुः आबाह्यार्चादिषु स्थापो नस्त्यांगं मां प्रपूजयत् पद्मोपस्पर्शार्हनादीनु उपाचारानु प्रकल्पयत् धर्मादिभिश्चो नवभिः कल्पयित्वासनं मम पद्मम् अष्टदलं तत्र कर्णिकाके सरोज्जलम् उभाभ्यां वेदतन्त्राभ्यां मह्यं तु भयोसिद्धये सुदर्शनं पाञ्चजन्यं गदासि यूधो गदायीषु धनुर्हालनो मुसलं कौस्तुभं मालं श्रीवत्सञ्चानुपूजयेत् नन्दं सुनन्दं गरुडं प्रचण्डं चण्डमेव च महाबलं बलं चैव कुमुदं कुमुदेक्षणं दुर्गां विनायकं व्यासं विश्वकसेनो गुरुनो सुराणो स्वे स्वे स्थानत्वभिमुखानो पूजयेद् प्रोक्षणादिभिः चान्दोनो चान्दोनो शिरो चान्दोनो शिरो कर्पूरो कुमकुमाः गुरुवासितै सलिलै स्नापयेत् मन्त्रैर्नित्यदा भविते सति शर्णो घर्मानुवाकेन महापुरुषविद्यया पौरुषेणापि सूक्तेन सामभिराजनादिभिः वस्त्रोपोबीताभरणो पत्रोस्रग्गन्धलेपणैः अलङ्कुर्वेत स प्रेममद्भक्तो मां यथोचितं पाद्यम् आचमनीयञ्च गन्धं सुमनसो अक्षतान् धूपो दीपोपोहार्याणि दद्यात्मे श्रद्धयार्चकः गूढो पायसो सर्पिंसि संकुल्या पूपमोदकान् संजावदधीसूपांश्च नैवेद्यं सति कल्पयेत् अभ्यांगो उन्मर्दनादर्शन दन्तो धावाभिषेचनम् अन्याद्दो गीतो नेत्वानि पर्वणि सूरुताहन्यहं विधिना विहिते कुण्डे मेखला गर्तो वेदिभिः अग्निम् आधायो परितः समूहे पानिनो उदितं परिस्तेर्याथो पर्योक्षेत् अन्वाध्यायो यथाविधि प्रेक्षण्याशाद्दो द्रव्याणि प्रोक्षाग्नो भावयेतसां तप्तो जम्बो नदो प्रोक्षं शङ्कोचक्रगदाम्बुजै लषच्चतुर्भुजं शान्तं पद्मोकिञ्जालुकवाससं स्फुरात्किरीटकटको कोटिसूत्रो वराङ्गदां शिवत्सो वक्षसं भ्राजत् कौस्तुभं वनमालिनं धायन् अभ्यार्चो दारुणि अभिशाभिघृतानि च धायन् अभ्यार्चो दारुणि हविषाभिघृतानि च
प्राशाज्यो भागा बाघारो दत्वाचाज्यो प्लुतम हवि जुहुयात मूल मंत्रेण षोरशोर्चावोदानतो धर्मादिभ्यो यथान्नायं मंत्रैर् सृष्टि कृतं बुधः अभ्यर्चाथो नमस्कृतो पार्षदेभ्यो बलिं हरेत् मूलमंत्रं जपेत् ब्रह्म स्मरण नारायणात्मकं दत्याचमनम् उच्छेशं विश्वकसेनायो कल्पयित् मुखोवासं सुरोभिमत् तम्बूलाद्यम् अथार्हयित् उपोगायनो गृणन् नित्वन् उपोगायन् गृणन् नित्वन् कर्माण्यभिनयनो मम मत्कथः श्रावयन् शृण्वन् मुहूर्तं खनिको भवेत् स्तवैरुच्चावचे स्तोत्रै पौराणै प्राकृतैरपि स्तुत्वा प्रसीदो भगवन् इति वन्देतो दण्डवत् शिरोमत्पादयोः कृत्वा बाहुभ्याञ्च परस्परं प्रपन्यं पाहि माम् ईशो भीतं मृत्युगहार्णवात् इति शेषां मया दत्यां शिरस्साधाय सादरम् उद्वासयेच्चेत् उद्वास्यं ज्योतिर्ज्योतिषी तत्पुनः अर्चादिषु यदा यत्र श्रद्धा मां तत्रोचार्चयेत् सर्वभूतेषु आत्मनि च सर्वात्मा अहम् अवस्थितः एवं क्रियायोगो पथै पुमानो वैदिकतान्त्रिकै अर्चयन् उभयतुः सिद्धिं मत्तो विन्दति अभीप्सितं मदर्चां संप्रतिष्ठाप्य मन्दिरं कारयद्धिरं पुष्पोद्दानानि रम्यानि पूजा पूजा यात्रोत्सवाश्रितान् पूजादीनां प्रवाहार्थं महापर्वोऽश्वथान्यहं क्षेत्रेणापनो पुरो ग्रामानो दत्याः मत्साष्ट्रीर्तामियात् प्रतिष्ठया सार्वभौमं सद्मना भुवनत्रयं पूजादीना ब्रह्मलोकं त्रिभिर्मत्सम्मतां इयात् ममेव नैरपेक्षेण भक्तियोगेन विन्दति भक्तियोगं स लभत एवं ज पूजयेत् मां यः स्वदत्यां परैर्दत्यां हरेतसुरो विप्रयो वृत्तिं स जायति बीडो भोग वर्षाणाम् अजुताजुतं कर्तुश्च सारथिर्हेतोरनुमोदितुरेश च कर्तुश्च सारथिर्हेतोरनुमोदितुरेश च कर्माणां भागिनः प्रेतो भूयो भूयसि त्वत्फलम् इति श्रीमद्भागवते महापुराणे परमहंससंहितायां वैयासिक्याम् एकादशस्कन्धे सप्तविंशोऽध्यायः समाप्तः अथो श्रीमद्भागवते महापुराणे परमहंससंहितायां वैयासिक्याम् एकादशस्कन्धे अष्टाविंशोऽध्यायः प्रारम्भः श्री भगवान् वाचो परोषभावकर्माणि न प्रशंसेत् न गर्हेत् विश्वमेकात्मकं पश्यन् प्रकृत्वा पुरुषेण च परोषभावकर्माणि यः प्रशंसति निन्दति साशु भ्रशति स्वार्थाद् असत्त्वाभिनिवेशतः तैयसे निद्रयापन्ने पिण्डस्थो नष्टचेतनः मयां प्राप्नोति मित्वं वा तद्वद्नानार्थो दृक्पुमान्
किं भद्रं किं अभद्रं वा द्वैतस्वावस्तुनः किं वाचोदितं तद् अनृतं मनसा ध्यातमेव च छया प्रत्याहवया भाषा छया प्रत्याहवया भाषा हि असंतो ओपि अर्थकारिणः एवं देहादयो भावा जच्छन्त्वा मृत्युतो भयम् छाया प्रत्याहवयास् अगेन छाया प्रत्याहवया भाषा हि असंतो ओपि अर्थकारिणः एवं देहादयो भावा जच्छन्ति आमृत्युतो भयम् आत्मैव तदिदं विश्वं सृजते सृजति प्रभुः त्रायते त्राति विश्वात्मा ह्रियते हरतीश्वरः तस्मात् नैहात्मनो अन्यस्मात् अन्यो भावो निरूपितः निरूपिते अयं त्रिविधा निर्मूला भातिरात्मनि इदं गुणमयं विद्धि त्रिविधं मायया कृतम् एतद् विद्वानो मदुदितं ज्ञानो विज्ञानो नैपुणं न निन्दति न च स्तौति लोके चरोति सूर्यवत् प्रत्यक्षेनानुमानेन निगमेन आत्मसंविदा आद्यान्तवादसज् ज्ञात्वा निस्सङ्गो विचरेदिह श्री उद्धव वाचो नैवात्मनो न देहस्य संस्कृतिर्दृष्टिर्दृश्यो अनात्मस्वादृशोरीशो कस्योस्यात् उपलभ्यते आत्मा अव्यायो अगुणः शुद्धः स्वयं ज्योतिरनावृतः अग्निवद्दारुवच्चिद्देहो कस्येहो संस्कृतिः श्री भगवान् वाचो यावद्देहेन्द्रियो प्राणैरात्मनः सन्निकर्षणं संसारः फलोवांस्तावत् अपार्थो ओपि अविवेकिनः अर्थे हि अविद्यमाने ओपि अर्थे हि अविद्यमाने ओपि संस्कृतिर्न निवर्तते धायतो विषयान् अशो स्वप्ने अनर्थागमो यथा यथा हि अप्रतिबुद्धस्य प्रश्रापो भवनर्थभित् स एव प्रतिबुद्धस्य न वै महाय कल्पते शोको हर्षो भयो क्रोधो लोभो मोहो स्पृहादयोः अहङ्कारस्यो दृश्यन्ते जन्मो मृत्युश्च अनात्मनः देहेन्द्रियो प्राणो मनो अभिमानो जीवो अन्तरात्मा गुणकर्ममूर्तिः सूत्रं महान् इति उरुधेवो गीतः संसारो अधावति कालतन्त्रः अमूलमेतद् बहुरूपरूपितं मनो वचः प्राणशरीरकर्म ज्ञानासीनो उपासनया शितेन छित्त्वा मुनिर्गां विचरति अतृष्णः ज्ञानं विवेको निगमः तपश्च प्रत्यक्षं मैतेह्यमथानुमानम् आद्दन्तयोरसो यदेव केवलं कालश्चो हेतुश्च तदेव मध्ये यथा हिरण्यं सकृतं पुरस्ताद् पश्चाच्च सर्वस्य हिरण्मयस्य तदेव मध्ये व्यवहार्यमानं नानापोदेशैरहमस्य तद्वत् विज्ञानमेतद् त्रियो वस्तुमङ्गो गुणत्रयं कारणो कार्यकर्तृकोति समन्वयेन व्यतिरेकतश्च येनैव तुर्येण तदेव सत्यं न यत् पुरस्तात् उतो जन्य
पश्चाद मध्ये च तन्नो व्यापदेशमात्रम् भूत्वं प्रसिद्धांचो परेण यद्यत् तदेव तत्साद इति मे मनीषा अविद्यमान उपि अवभासते यो वैकारिको राजसो सर्ग एष ब्रह्म स्वयं ज्योतिरतो विभाति ब्रह्मेन्द्रियार्थात्मो विकारचित्रम् एवं स्फुटं ब्रह्म विवेकहेतुभिः परापवादेन विशारदेन छित्त्वात्मो सन्देहम् उपारमेतो सानन्दतुष्टो अखिलकामुकेभ्यो नात्मा वपुः पार्थिवो मेन्द्रियाणि देवाहि अशूर्वायु जलं हुतासा मनु अन्नमात्रं धिषणा चो सत्यम् अहं कृतिः खं खितिर् अर्थो साम्यं समाहितैक करणैर्गुणात्मभिर् गुणो भवेत् मद् सुविरक्त धामनः विक्षिप्यमानैरुतो किं नु दूषणं घनैरुपेत्वैर्विगत्वैरवे किं यथा नभो वायुनलाम्बुभूगुणैर्गतागत्वैर्वर्तुगुणैर्न सज्जते यथा नभो वायुअनलाम्बुभूगुणैर् गतागतैर्वर्तुर्गुणैर्न सज्जते तथाक्षरं सत्तो रजःस्तमो मलयि रहं मतिः संस्कृतिहेतुभिः परं तथापि सङ्गः परिवर्जनीयो गुणेषु माया रुचिते सुतावत् मद्भक्तियोगेन दिरेन यावत् रजो निरस्येत मनः कषायः यथामयो असाधु चिकित्सितो नृणां पुनः पुनः सन्तु उदोति प्रहोरण एवं मनो अपक्को कषायो कर्म कुयोगिनां विद्धति सर्वसंज्ञं कुयोगिन जे विहितान्तरायैर्मनुष्यो भूत्वै स्त्रीदशोपसृष्ट्वै ते प्राक्तन अभ्यासबलेन ते प्राक्तन अभ्यासबलेन भूयो युञ्जन्ति योगं न तु कर्मतन्त्रं करोति कर्म क्रियते च जन्तुः केनापि अशौचोदितो आनिपातात् न तत्रो विद्वान् प्रकृतौ स्थिरोऽपि निवृत्ततृष्णः स्वसुखानुभूत्या तिष्ठन्तम् आसीनम् उत तिष्ठन्त्यम् आसीनम् उत व्रजन्तं शयानं उक्षन्तम् अदन्तम् अन्यं स्वभावम् अन्यत् किम् अपि हो मानमात्मानम् आत्मस्थो मतिर्न वेद यदि स्म पश्यति अषदिन्द्रियार्थं नानानुमानेन विरुद्धमन्यत् न मन्नते वस्तुतया मनीषी स्वाप्नं यथोत्थायोतिरोदधानं पूर्वं गृहीतं गुणकर्मचित्रं मज्ञानमात्मनि अभिविक्तांगो पूर्वं गृहीतं गुणकर्मचित्रम् अज्ञानम् आत्मन्याभिविक्तमङ्गो पूर्वं निगृहीतं गुणकर्मचित्रम् अज्ञानम् आत्मन्याभिविक्तमङ्गो निवर्तते त्वत् पुनरीक्षयैव
न गृह्यते नापि विसृज्यात्मा तथा हि भानो उरुदायो नृचक्षुषां यथा हि भानो उरुदयो यथा हि भानो हृदयो यथा हि भानो हृदयो नृचक्षुषां तमो निहन्यत् न तु सद्विधत्वे एवं समीक्षा निपुणा सती मे हन्यात्तमिश्रम पुरुषस्य बुद्धेः एष स्वयं ज्योतिरजो अप्रमेय महानुभूतिः सकलानुभूतिः एको अद्वितीयो वचसां विरामे जेने सीता बागो शवोश्चरन्ति एतावन् आत्मसन्मोह जद विकल्पस्तु केवले आत्मनृते आत्मनृते स्वमात्मनम् अवलम्बो नहि न यस्य हि अगेन एतावानात्मसन्मोह यद विकल्पस्तु केवले आत्मनृते स्वमात्मनम् अवलम्बो न यस्सो हि जन्नामकृतिभिर्गाह्यं पञ्चवर्णमबाधितं यन्नामकृतिभिर्गाह्यं पञ्चवर्णमबाधितं व्यार्थेनापार्थो बाधो अयं द्वयं पण्डितमानिनां योगेन अपक्वयोगस्य युञ्जतः कायो उत्थित्वै उपसर्गैर्विहन्येतो तत्रायं विहितो विधिः योगधारणया कांश्चित् दासन्नैधारणायान्वितै योगोधारणया कांश्चिद् आसनैर्धारणान्वितै योगोधारणया कांश्चिद् आसनैर्धारणान्वितै तमो मन्त्रौषधै कांश्चिद् उपासर्गानो विनिर्दहित् कांश्चिद् ममानुध्यानेन नामो संकीर्तनादिभिः योगेश्वरानुवृत्त्वा बाहन्यद् अशुभानशनैः केचित् देहमिमं धीरः सुकल्पं वयसि स्थिरं विधायो विविधोपायैर्रथो युञ्जन्ति सिद्धये केचित् देहमिमं धीरः सङ्कल्पं वयसि स्थिरं विधायो विविधोपायै अथो युञ्जन्ति सिद्धये न हि त्वत्कुशलाद्रित्वम् तदायासो हि अपार्थकः अन्तो बत्तात् शरीरस्य अन्तोर्बत्तात् शरीरस्य फलस्यैव वनस्पतिः न हि त्वत् कुशलाद्रित्वं तदायासो हि अपार्थकः अन्तो बत्तात् शरीरस्य फलस्यैव वनस्पतिः योगं निषेवतो नित्यं कायश्चेत् कल्पतामियात् तत्श्रद्धोधानात् न मतिमानो योगो मुत्सृज्यो मत्परः योगोचर्यामिमां योगी विचरन् मदुपाश्रयुः नान्तरायैर्विहन्येत निष्प्रियः सुदुःखानुभु इति श्रीमद्भागवतमहापुराणे परमहंस संहितायां वैयासिकं दशमस्कन्धे श्रीभगवद् उद्धव संवादे परमार्थनिर्णयो अष्टाविंशोऽध्यायो समाप्तः। अथो श्रीमद्भागवतमहापुराणे परमहंस संहितायां वैयासिकं एकादशस्कन्धे एकोनत्रिंशोऽध्यायः प्रारम्भः। श्री उद्धव उवाच।
दुस्तराम इमाम मन्ने जोगोचर्याम मनात्मनः यथांजसा पुमानो सिद्धेद तन्मे ब्रूहि अंजसा च्युतो प्रायसहो पुंडरीकाक्षो जुंजन्तो योगिनो मनः विशीदन्ति असमाधानात् मनो निग्रहो कर्षितः अथातो आनंद दुघम पादो अथातो आनंद दुघम पदांबुजम हंसः सैरम अरविंद लोचन अथातो आनंद दुघम पदांबुजम हंसः सैरन अरविंद लोचन सुखम नो विश्वेश्वरो योगकर्मोभिस्तन्माययामि विहता न मानिनः अथातो आनंद दुघम पदांबुजम हंसः सैरन अरविंद लोचन सुखम विश्वेश्वरो योगकर्मोभि तन्मयाया अमि विहता न मानिनः किं चित्रम अच्युतो तवै तद् अशेष बन्धो किं चित्रम अच्युतो तवै तद् अशेष बन्धो दासेषु अनन्न शरणेषु जदात्म सात्यम यो अरोचयत् सहो मृगै स्वयं ईश्वरानां श्रीमत् किरीटो टटो पीड़ित पाद पीठ तम त्वाखिलात्मदैतेश्वरम् आश्रितानं सर्वार्थदं सकृतो विदित विदित्श्रयेद कोनु तम त्वाखिल आत्मदैतेश्वरम् आश्रितानं सर्वार्थदं सकृतो विदिश्रजेत कोनु कोवा भजेत किमपि विस्तृतये अनुभूत्वै किंवा भवेद् न तव पदार पादरजो जुसामन तं त्वाखिलात्मदैतेश्वरामाश्रितानं सर्वार्थदं सकृतो विदिश्रियेत कोनु तं त्वाखिलात्मदैतेश्वरमाश्रितानं सर्वार्थदं सकृतो विदिश्रियेत कोनु को वा भजेत किम् अपि विस्तृतये अनुभूत्वै किंवा भवेद् न तव पदा पादरजो जुषामन नैव उपयन्ति अपचितिम् नैव उपयन्ति अपचितिम् कवयोस्तवेषु ब्रह्मायुषापि कृतो मृद्धमुतः स्मरन्तः नैव उपयन्ति नैव उपयन्ति अपचितिम् कवयोस्तवेषु ब्रह्मायुषापि कृतो मृद्धमुदः स्मरन्तः जो अन्तर्बहिस्तनुभृताम् अशुभं विधुन्मन् आचार्य चैत्यवपुषा स्वगतिं स्वगतिं व्यनक्ति श्रीसुकुवाचो इत्युद्भवेन अत्यानुरक्तचेतसा श्रीसुकुवाचो इत्युद्भवेन अत्यानुरक्तचेतसा पृष्ठो जगत्किरणकः स्वाशक्तिभिः गृहीतमुत्तित्रयो ईश्वरेश्वरो जगादो सप्रेमो मनोहरस्मितः श्री भगवान वाचो हन्तो ते कथय स्वामी ममो धर्मानु सुमंगलानु जानो श्रद्धया चरण मर्तो मृत्युं जयति दुर्जयम् कुर्यात् सर्वाणि कर्माणि मदर्थं शनकैः स्मरन्
मर्यार्पितो मनोचित्तो मद्धर्मात्मो मनोरथिः देशानुपुन्नान आश्रयेतो मद्भक्तो हि साधुभिः श्रितानो देवासुरो मनुष्येषु मद्भक्ता चरितानि च पृथक्षत्रेण वा मह्यं पर्वो यात्रा महोत्सवानु कारयेद् गीतो नृत्वाद्वैर् महाराजो विभूतिभिः ममेव सर्वभूतेषु बहिरन्तरपावृतम् इक्षेत्वात्मनि चात्मनं यथाखं ममलाशयोः इति सर्वाणि भूतानि मद्भावेन महाद्दुते सभाजयन् मन्नमानो ज्ञानं केवलमाश्रितः ब्रह्मणे पुक्कशे स्थेने ब्रह्मणे अर्भके स्फुलिङ्गके अक्रूरे कुरके चैव समुद्रे पण्डितो मतः नरेषु अभिघ्नं मदभावं पुंसो भावयतु अचिरात् स्पर्धा सुयातिरस्कारः साहङ्कारा वियन्ति हि विसृज्योस्मयो मानानो श्वानो दृशं विराञ्चो दैहिकीं प्रणमे दण्डवाद भूमौ आसच्चाण्डालोगोखरं जावाद सर्वेषु भूतेषु मद्भावो नोपजायते तावद्देवम् उपासितो वाङ्मनः कायो वृत्तिभिः सर्वं ब्रह्मात्मकं तस्यो विद्यात्मोमनीषया परिपश्यन् उपरमित् सर्वतो मुक्तसंशयोः अयं हि सर्वकल्पानां सदृशीणो मतो मम मद्भावः सर्वभूतेषु मनोवाक्कायो वृत्तिभिः न हि अङ्गोपक्रमे ध्वंसो नह्यङ्गोपक्रमे ध्वंसो मद्धर्मसो उद्धवानोऽपि मया व्यवसितः सम्यग् निर्गुणत्वाद् अनाशिषः जो जो मयि परिधर्मः जो जो मयि परिधर्मः कल्पते निष्कलायुचित् तदा यासो निरर्थः स्वत् भयादेरिवोषत्वम् एषा बुद्धिमतां बुद्धिर्मनीषा च मनीषिणां यत् सत्यम् अनृतेनेह मर्तेनाप्नोति अमृतम् एषो ते अविहितः कृष्णो ब्रह्मोवादस्य संग्रहो समासो व्यासविधिना देवानामोऽपि दुर्गमः अभिघ्नशस्ते गदितं ज्ञानं विस्पष्टमुक्ति विस्पष्टयुक्तिमत् अभिघ्नशस्ते गदितं ज्ञानं विस्पष्टयुक्तिमत् एतद्विज्ञायो मुच्येतो पुरुषो नष्टो संशयोः सुविविक्तं तवो प्रश्नं मयैतदोऽपि धारयेत् सनातनं ब्रह्मगुह्यं परं ब्रह्माधिगच्छति जयेतद् मम भक्तेषु सम्पद् दद्यात् सुपुष्कलं य एतद् मम भक्तेषु सम्पद् अद्यात् सुपुष्कलं तस्याहं ब्रह्मदायसो ददामि आत्मानम् आत्मना य एतत् समोधीरित य एतत् समोधीत य एतत् समोधीत पवित्रं परमं शुचि स पूयेताहरहर्मानं ज्ञानदीपेन दर्शयन् य एतत्
समधीत पवित्रम परमं शुचि स पुयेता अहरहर्मा ज्ञानदीपेन दर्शयन् एतत्श्रद्धया नित्यम् अवग्रहो शृण्वद् नरो मयि भक्तिं परां कुर्वन् कर्मभिर्न स बद्धते अपि उद्धवो तया ब्रह्म सखे समोबधारितम् अपि ते विगतो मोहो शोकोश्चासो मनोभवः नैतत्तया दाम्भिकाया नास्तिकायो सठाय च अशुद् अश्रुषोरभक्तायो दुर्विनीतायो दीयताम् एतैर्दोषैर्विहीनायो ब्रह्मन्नायो प्रियाय च साधवे साधवे शुचये ब्रूयात् भक्तिः स्यात् शूद्रजोषितां नैतद्विज्ञायो जिज्ञासोर्ज्ञातव्यम् अवशेषिते नैतद्विज्ञायो जिज्ञासोर्ज्ञातव्यम् अवशिष्यते पीत्वा पीयूषम् अमृतं पातव्यं नावशिष्यते ज्ञाने कर्मणि योगे च वार्तायां दण्डधारणे जावानर्थो नृणां तातो तावांस्ते अहं चतुर्विदः मर्तो यदा त्यक्त समस्तकर्मा निवेदितात्मा विचिकीर्षितो मे मर्तो यदा त्यक्त समस्तकर्मा निवेदितात्मा विचिकीर्षितो मे तदा मृतत्वं प्रतिबद्धमानो मयात्मभूयायो च कल्पते वै श्री सुकुवाचो स एवम् आदर्शितो योगमार्गः स्तदुत्तमः श्लोकवचो निशम्य बध्याञ्जलिः पृत्तोपोरुद्धकण्ठो न किञ्चिद् ऊचे अश्रुपरिप्लुताक्षः विष्टभ्यो चित्यं प्रणयाबघूर्णं धैर्येन राजन् बहुमन्नमानः कृताञ्जलिः प्राहो जदुवीरं सृष्णास्पृशंस्तच्चरणारविन्दं श्री उद्धव वाचो विद्रावितो मुहो महान्धकारो याश्रितो मे तव सन्निधानात् विभावसो किं नु समीपगस्यो शीतं तमोभि प्रभवन्ति अजाद्य प्रत्यर्पितो मे भवतानुकम्पिना प्रत्यर्पितो मे भवतानुकम्पिना भृत्वायो विज्ञानमयोः प्रदीपः हित्वा कृतज्ञस्तव पादमूलम् को अन्यं समियाच्छरणं तदीयं बृक्नश्च मे सुधिरः स्नेहपाशो दशार्हो वृषि अन्धको सात्ततेषु प्रसारितः सृष्टि विवृद्धये प्रसारितः सृष्टि विवृद्धये त्वया स्वमायया हि आत्मसुबोधो हेति हेति न नमोस्तु ते महायोगिन् प्रपन्यम् अनुसाधिमां यथा त्वचरणां भजे नमोस्तु ते महायोगिन् प्रपन्यम् अनुसाधिमां यथा त्वचरणां भजे रतिः स्वाद् अनुपायिनी श्री भगवान् वाचो गच्छोद्भव मया दिष्टो बद्रियाख्यं ममाश्रमं तत्रो मत्पादो तीर्थोदे स्नानोपो स्पर्शोणैः शुचि क्षय इक्षयालकानन्दया इक्षयालकानन्दया नन्दया विधूताशेषकलमसः
बशानो बलकलानि अंगो वन्नो भूगु सुखो निष्प्रिय तितिक्षुर्द्वन्द्वो मात्राणां तितिक्षुर्द्वन्द्वो मात्राणां सुशीलः संजितेन्द्रियः शान्तो समाहितो धिया ज्ञानो विज्ञान संयुतः मर्तो अनुशिक्षितं यत् ते विविक्तो मनुभावयन् मयावेशितो वाक्चित्तो मद्धर्मो निरतो भवो अतिव्रज्यो गतिस्तिस्रो अतिव्रज्यो गतिस्त्रिशो ममे शशि ततः परम श्री सुकुमाच स एवम् उक्तो हरि मेधसो धवः प्रदक्षिणं तत् परिसृत्तो पादयोः शिरो शिरो निधाय श्रुकलाभिर् आद्रो धीर् नसिंच अदन्दो परो ओपि अपक्रमे सी सुकुवाचो स एवम् उक्तो हरि अगेन सी सुकुवाचो स एवम् उक्तो हरि मेधसो धवः प्रदक्षिणं तत्परिसृत्तो पादयोः शिरो निधाय श्रुकलाभिर् आद्रोद्धीर् न्यसिंचात् दंडो अदंड परो ओपि अपक्रमे सुदुस्त्याज्यो स्नेहो वियोग कातरो सुदुस्त्याज्यो स्नेहो वियोग कातरो न शक्नुवं स्वं परिहातु मातुरः कृच्छं जजो मूर्धनि भर्तिर्पादुके बिभ्रत् बिभ्रन् नमस्कृतो जजो पुनः पुनः सुदुस्त्याजो स्नेहो वियोग कातरो न शक्नुवं स्वं परिहातु मातुरः कृच्छं जजो मूर्धनि भर्तिर्पादुके बिभ्रन् नमस्कृतो जजो पुनः पुनः ततःस्तम् अन्तर्हृदि सन्निवेशो गतो महाभागवतो विशालाय विशालं यथोपोदिष्टां जगदेकबन्धुना ततः समस्थायु हरेरगादगतिं या एतद् आनन्दसमुद्रोसंवृतं ज्ञानामृतं भागवतायु भासितम् कृष्णेन योगेश्वरो सेवितांघ्रिणा सच्छ्रद्धया सेव्यो जगद्विमुच्यते भयो भवभयम् अपहन्तुं ज्ञानविज्ञानसारं निगमक्रीद् उपोजर्हे भृङ्गवद् वेदसारम् अमृतं मुदधीत्वशापाययत् भृत्वर्गान् पुरुषो मृषभाम् आद्यं कृष्णसंज्ञं नतोऽस्मि कृष्णसंज्ञं नतोऽस्मि इति श्रीमद्भागवती महापुराणे परमहंससंहितायां वैयासिक्यां एकादशस्कन्दे भगवद् उद्धव संवादे बद्रियाश्रमो प्रवेश नाम एकोनविंशो अध्यायः समाप्तः। अथो श्रीमद्भागवत परमहंस संहितायां वैयासिक्यां एकादशस्कन्दे त्रिंशो अध्यायः प्रारम्भः। सिरजोवाचो ततो महाभागवतो उद्धवे निर्गते वनं दारवत्यां किमकरोद् भगवान् भूतभावनः ब्रह्म शापोपो संसृष्टे स्वकुले
यादवर शभः प्रियोषिं सर्वनेत्राणां त्वनुं स कथमत्तयो प्रत्याक्रष्टुं नयनमबला यत्र लग्नं न सेकु कर्णाभीष्टं न सरति ततो यत् सताम् आत्मोलग्नम् यत्श्रीर्वाचम् जनयति रतिं किङ्नुमानं कवीनां दृष्ट्वा जिष्णोर्जुधिरथगतं यच्च तत् साम्यं युः श्रीऋषिवाच दिवि भुवि अन्तरिक्षे श्रीऋषिवाच दिवि भुवि अन्तरिक्षे च महत्पतानो समत्थितानो दृष्ट्वासीनानो सुधर्मायं कृष्णः प्राहु जदून इदं भगवान् वाच एते घोरा महत्पाता दारवत्यां जमके तवः मुहूर्तम् ओपि नास्थेयम् अत्रो न जदुपुङ्गवः स्त्रियो बालश्चो वृद्धश्चो शङ्खोद्धारं व्रजोस्थितः वयं प्रभासं जस्यामो यत्तो प्रत्यक्सरस्वती तत्राभिषिच्यो शुचयोः उपश्योः सुसमाहितः देवतः पूजयिष्यामः स्नपनालेपानार्हनै ब्राह्मणांस्तु महाभागान् कृतो स्वस्पायणाभयं गोभूहिरण्य वासुभिर्गजासो रथो वेश्मभि विधिरेष हि अरिष्टग्न मङ्गलायनम् उत्तमम् देवो द्विजो गवां पूजा भूतेषु परमो भवः इति सर्वे समाकर्णो यदुवृद्धा मदुद्दिशः तथेति नौभिरुत्तीर्य प्रभासं प्रजजुरथै तस्मिन् भगवता दिष्टं यदुदेवेन यादवः चक्रुः परमया भक्ता सर्वश्रेयोपोवृंहितं ततः तस्मिन् महापानम् ततः तस्मिन् महापानं पपूर्मैरीयकं मधु दिष्टो बिभ्रंशितो धियो जद्रव्यैर्भर्षति मतिः महापानाभिमत्यानां वीराणां दीप्तचेतसां कृष्णमाया विमूढानां सङ्घर्षः सुमहान् अभूत् जुजुदुः क्रोधो संरभ्या बेलायाम् आततायिनः धनुर्भिरसिभिर्भल्लैर्गदाभिस्तमरोऽष्टिभिः पतत्पताकै रथोकुञ्जरादिभिः खरोष्ट्रो गोभिर्महिषैर्नरैरपि मितः समेत्त्वाश्वतरै सुदुर्मदानहनन् शरैर्दद्भिरिवो दीपावनि प्रद्युन्वसान्वौ जुधि रूढमत्सरा मत्सरौ अक्रूरो भोजौ अनिरुद्धो सात्विकी सुभद्रो सङ्ग्रामजितौ सुदारुणौ गदौ सुमित्रो सुमित्रासुरथौ समीयतु अन्ये च जीवै निषठोल्लुकादयुः सहस्रजित्क्षतोजित् भानुमुख्या अन्न अन्यमाश्वाद्यो मदान्धकारिता जग्नोर्मुकुन्देन विमोहिता भृशं दशारुहो वृषि अन्धको भोजो सत्त्वता मध्वर्बुदा माथुरसूरसेनः विसर्जनाः कुकुरः कुन्तयश्च
मिथस्तु जगनुः सुविसृज्य सौहृदम्। पुत्रा अयोद्धनो पितृभिर् भातृभिश्च सश्रियो दौहित्रो पितृव मातुलै मित्राणि मैत्रै सुहृदः सुहृद्भिर् ज्ञातिं स्तुह स्तु अहनन् ज्ञातयो एव मूराः सरेषु ह्रियमानेषु भज्यमानेषु ध्वन्यसु शस्त्रेषु क्षीयमानेषु मुष्टिभिर्जरूरेरकः ता वज्रकल्पा हि अभवन् परिघाः मुष्टिना भृताः जघ्नर्दिशास्त्वयि जघ्नर्दिशास्त्वयि कृष्णेन वार्जो मानस्तु तञ्चति प्रत्योनिकं मन्नमाना बलोभद्रंचो महिता हन्तुं कृतो धियो राजन् राजन्यापन्या आतुताहिना अथो तौ अपि संक्रुद्धो उद्दमो कुरुनन्दनो एरका मुष्टि परिघो चरन्तो जगनतुर जदि ब्रह्म सापोपसृष्टानां कृष्णो माया वृतात्मनं स्पर्धा क्रोधो क्षयं निन्ने वैनो भोगनीर जथावनम् एवं नष्टेषु सर्वेषु कुलेषु शेषु केशवः अवतारितो भुवो भारो इति मेने अवशेषितः रामः समुद्रबेलायां जोगमस्थायो पौरुषं तत्याज लोकं मनुष्यं संयुज्यात्मनमात्मनि राम निर्जानमालोक्यो भगवान् देवकीशतः निशसादधरोपस्ते तुषीम् आशादो पिप्पलं बिभ्रच्चतुर्भुजं रूपं भ्राजिष्णु प्रभया स्वया दिशो वितिमिराः कुर्वन् विधूमो इवो पावकः शिवसांको घनश्यामं तप्तो हाटकोवर्चसं कौशेयाम्बरो जुग्मेन परिभीतं सुमंगलं सुन्दरस्मितो वक्ताब्जं नीलकुन्तलमण्डितं पुण्डरीकाभिरामाक्षं स्फुरत् मकरकुण्डलं कोटिशूत्रो ब्रह्मसूत्रो किरीटो कटकांगदै हारनुपुरो मुद्राभि कौस्तुभेन विराजितं वनमाला परित्वांगो वनमाला परित्वांगं मूर्तिमद्भिर्निजायुधै कृत्तो कृत्तो उरौ दक्षिणे कृत्तो उरौ दक्षिणे पादं आसिनं पंकजारुणं मुसलावो शेषायः वनमाला परितांग्यं मूर्तिमद्भिर्निजायुधै कृत्तोरौ दक्षिणे पादं आसिनं पंकजारुणं मुसलावो शेषायः खंडो कृतेयोर्लुब्धको जरा मृगशाकारं तच्चरणं बिव्याधो मृगसंकया चतुर्भुजं तं पुरुषं दृष्ट्वा स कृतकिल्बिषः भीतः पपात शिरसा पादयोरसुरोद्दिशः अजानता कृतं इदं पापेन मधुसूदन खन्तुम् अर्हसि पापस्यो उत्तम श्लोको मे अनुघो जस्मानुस्मरणं जस्यानुस्मरणं नेनाम् अज्ञानधान्तनाशनं वदन्ति तस्य ते विष्णो मया साधु कृतं प्रभो तन्मासु जहि वैकुण्ठो
पाप्नाहं मृगो लुब्धकं यथा पुनरहं तु एवं न कुर्यान् सदतिक्रमं यस्यात्मयोगरचितं न विदुर्विरुञ्चो रुद्रादयो अस्यो तनयः पतयो गिरां जे तन्मायया पिहितो दृष्टयो एतद् अञ्जोः किं तस्सते वयम् अशादगतयो गृणीमः यस्यात्मयोगरचितं न विदुर्विरिञ्चो रुद्रादयो अश्वत्तनयः पतयो गिरां जे तन्मायया पिहितोद्दृष्टयो एतदञ्जोः किं तस्सोति वयम् अशादगतयो गृणीमः शिवभगवान् उवाच मा भैर्जरे त्वम् उत्तिष्ठ काम एष कृतो हिमे जाहि त्वं मदनो ज्ञातः स्वर्गं सुकृतिनां पदम् इत्वा इत्यादिष्टो भगवता कृष्णेनेच्छा शरीरिना त्रिपरिक्रमो त्वं नत्या विमानेनो दिवं जजु दारुकः कृष्णो पदवीम् अनिच्छन् अधिगमतां वायुं तुलसिकामोदो माघ्रायाभिमुखं जजौ त्वं तत्रोत्तिगमो दुभिरायुधैर्वृतां हि अशत्थमूले कृतोकेतनं पतिं त्वं तत्रोत्तिगमाद्दुभिरायुधैर्वृतं हि अशत्थमूले कृतोकेतनं पतिं स्नेहो प्रूतात्मा निपपात पादयो रथादवप्लुतो शबास्फुलोषणः अपश्यतःस्तच्चरणाम्बुजं प्रभो दृष्टिः प्रनष्टा तमसि प्रविष्टा दिशो न जाने न लभे च शान्तिं यथा निशाम् उडुपे प्रनष्टे इति ब्रुवोति सुते वै रथो गुरुर्लाञ्छनं खम् उत्पातो रजेन्द्रो शाश्वध्वजो उदीक्षतः इति ब्रुवोति सुते वै रथो गुरुर्लाञ्छनः खमुत्पपातो रजेन्द्रो शाश्वध्वजो उदीक्षतः तम अन्न गच्छन् दिव्यानि विष्णु प्रहोरानि च तेनाति विस्मितात्मनं सूतो माहु जनार्दनः गच्छो दारवतीं सूतो ज्ञातिनां निधनं हितः शङ्करसनस्य निर्यानं बन्धुभ्यो ब्रूहि मद्दशाम् दारुकायाञ्च न स्थेयं भवद्भिश्च स्वबन्धुभि मया त्यक्तां जदुपुरीं समुद्रः प्लावयिष्यति स्वं सं परिग्रहं सर्वे आदायो पितरौ च नः अर्जुनेनावितः सर्वे इन्द्रप्रस्थं गमिष्यथो त्वं तु मद्धर्मम् आस्थायो ज्ञाननिष्ठो उपेक्षकः मन्मायाचरणाम् एताम् विज्ञायोपशमं व्रज इत्युक्त्वस्त्वं परिक्रम्य नमस्कृत्यो पुनः पुनः तत्पादौ सृष्णि उपाधाय दुर्मनः प्रजजौ पुरीम् इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्षां एकादशस्कन्दे श्रीभगवद् उद्धवसंवादे बद्र्याश्रमप्रवेशनाम त्रिंशोऽध्यायः समाप्तः।
अथो स्मद्भागवत महापुरुष परमहंस संहितायां वैयासिक्यां एकादश स्कंदे एकत्रिंशोऽध्यायः प्रारंभः शिशुकुवाच अथो तत्रागमत् ब्रह्मा भवान्या च समं भवः महेन्द्रो प्रमुखा देवा मुनयोः सप्रियेश्वरा पितरः सिद्धगन्धर्वा विद्याधरो महोरगः चारुणा यक्षरक्षांसी किन्नराप्सरसो दियः द्रष्टु कामा भगवतो निर्यानं त्वरमत्सुकः गायन्तश्चो गृणन्तश्चो शौरेः कर्माणि जन्म च बभ्रिषु पुष्पवर्षाणि विमानाबलिभिर्नवः कुर्वन्तः संकुलं राजन् भक्ता परमया युता भगवान् पितामहं भिक्षो विभूतिरात्मनो विभुः संयोज्यात्मनि चात्मनं पद्मनेत्रे नमीलयत् लोकाभिरामं स्वात्मनुं धारणाध्यानमङ्गलं योगो धारणयाग्नेर् जोगो धारयाग्नेर्यादग्धा धामम् अविशत्सकं लोकाभिरामं स्वात्मनुं धारणाध्यानमङ्गलं जोगो धारणयाग्नेर्यादग्धा धामाविशात्सकं दिवि दुन्दुभयो नेदुः पेतुषु मनसश्चखात् सत्यं धर्मो धृतिर्भूमेः कीर्ति श्रीश्चानु त्वं जजुः देवादयो ब्रह्ममोक्षा न विशन्तं स्वधामनि अभिज्ञातगतिं कृष्णं ददृशुश्चातिविस्मितः सौदामन्या यथाकाशे यान्ता हित्वा प्रमण्डलं गतिर्न लक्षते मर्त्वैर्यथा कृष्णस्यो दैवत्वै ब्रह्मो रुद्रादयस्ते तु दृष्ट्वा योगगतिं हरेः विस्मितास्तां प्रशंसान्तः शंसं लोकं जजुस्तदा राजन् परशो तृणुभृत् जनन्यापयेह मायाविरम्बनमवेहि यथा नटस्य सृष्ट्वात्मनेदम् अनुविशो विहृतो चान्ते संहृतो चात्मो महीनोपोरतः शास्ते मर्तेन यो गुरुसुतं जमो लोकनीतं ताञ्चानयत् चरणदो परमास्त्रदग्धम् जिज्ञे अन्तकान्तकम् अपि ईशम् अशो अनीशः किं शाबने सरयन् मृगयुः सदेहं मर्तेन जो गुरुसुतं जमलोकनीतं ताञ्च अनयाद् शरणदः परमास्त्रदग्धं जिज्ञे अन्तकान्तकम् अपि ईशम् अशौ आनीशः किं श्वाबने शरो नयान् मृगयों सदेहं तथापि अशेषस्थिति सम्भवाप्पैषु अनन्न हेतुर्जदशेषशक्तिधिक् नैक्षात् प्रणेतुं वपुरत्रोशेषितं मर्तेन किं स्वस्थगतिं प्रदर्शयन् ज एतां पातुरुत्थायो कृष्णस्य पदवीं परां प्रयतो कीर्तयेद्भक्त्या तामेवाप्नोति अनुत्तमं दारुको दारुकाम् एतो वसुदेवोग्रसेनयोः पतित्वा चरणौ अश्रैर्नश्चिञ्चाद् कृष्णविच्युतः
कथयामास निधनम वृषिणाम कृष्णसो नृपो तच्छ्रुतोद्विग्न हृदया जनः शोको विमूर्छितः तत्रो तत्रोस्म तरिता जगमो कृष्णो विश्लेष विह्वला व्यासवः सेरते यत्रो ज्ञातयो ग्रन्थो आननम् देवोकी रहिणी चैव वसुदेवस्तथा सुतो कृष्णो रामो अपश्यन्तः शोकार्ता विजहु श्रुतिं प्राणांशो विजहुस्तत्रो भगवद्विरहातुरः उपगुह्यो पतिंस्तातु चितामारुरुः स्त्रियः रामपत्नश्चो तद्देहम् उपगुह्याग्निमाविशन् वसुदेव पत्नस्तद्गात्रं प्रद्युन्नादीनो हरे स्मृषा कृष्णो पत्नो अविशद अग्निम रुक्किन्याद्यास्तदात्मिकः अर्जुनः प्रियसहो शक्षुः कृष्णस्य विरातुरः आत्मानं संतयामासो कृष्णो गीतैः सदुक्तिभिः बंधुनाम नष्टो गोत्राणाम अर्जुनः सांपरायिकं हतानं करयामासो यथावद् अनुपूर्वशः दारुकाम रहिना दारुकाम हरिना त्यक्ता दारुकाम हरिना त्यक्तां दारुकाम हरिना त्यक्तां समुद्रो अप्लावयत् क्षणात् वर्जयित्वा महाराजो श्रीमद्भगवदालयं नित्यं सन्निहितः स्तत्रो भगवान् मधुसूदनः स्मृत्वा शेषो शुभहरं सर्वमङ्गलमङ्गलं स्त्री स्त्रीबालो वृद्धान् आदायो हतो शेषान् धनञ्जयोः इन्द्रप्रस्थं समावेश्यो वज्रं तत्राभो सेचयत् श्रुत्वा सुहृद्वधं राजन् अर्जुनात्ते पितामह तं तु वंशोधरं कृत्वा जगमुः सर्वे महापथं या एतद्देवदेवस्य विष्णोः कर्माणि जन्म च कीर्तयेत् श्रद्धया मर्तः सर्वपापै प्रमुच्यते इत्थं हरेर्भगवतो रुचिरावतारो वीरजानि बालचरितानि च सन्तमानि अन्नत्रो चेहो च श्रुतानि गृह्णन्मनुष्यो भक्तिं परां परमहंसगतो लभेत इति श्रीमद्भागवते महापुराणे परमहंससंहितायां वैयासिक्याम् एकादशस्कन्धे मौसलं नाम एकत्रिंशोऽध्यायः समाप्तः इति अनेन सह एकादशस्कन्धो समाप्तम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् अशतो मा सद्गमयो तमसो मा ज्योतिर्गमयो मृतोर्मा मृतोर्गमयो रावीरावीर्मा एधि वाञ्छकल्पतरुवश्य कृपा सिन्धुभ्यो वच पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः।